हरे कृष्णा. हांग उपस्थित आशिल्ल्या सकळ वैष्णव आणि वैष्णवींक पुरुषोत्तम मासाचे पद्मिनी एकादशीक भगवत पुराणा कोंकणी हांगेल तर्फेन मनस्पूर्वक स्वागत करता. सुरवेक गुरुल्यांनी देवान स्मरण करून आयचे कार्यक्रम शुरू करूया. सुरवेक मंगलाचरणम सांगता. हरे कृष्णा. ओम अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरुवे नमः. श्री चैतन्य मनोभीष्टं स्थापितं येन भूतले स्वयं रूप कदा मह्यं ददाति स्वपदान्तिकं. वन्देऽहं श्रीगुरुः श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश्च श्रीरूपं सागरजातां सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजन सहितं कृष्ण चैतन्य देवं श्री राधा कृष्ण पादान् सहगण ललिता श्री विशाखान्वितांश्च. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छा कल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे. हरे कृष्णा. सो आता आमी सुरवेक पुरुषोत्तम मासांतून 15 चॅप्टर रिसाइड करता आसाची. सो आता 15 चॅप्टर आमी सुरवेक रिसाइड करूया. या 15 चॅप्टर रिसाइड करूया त्याची 1 to 5 मंदाकिनी माताजी, 6 to 10 मधुमती माताजी, 11 to 15 सौम्या माताजी आणि 16 to 20 कमलाक्षपई प्रभुजी. हरे कृष्णा. मंदाकिनी माताजी तुम शुभ करें. हरे कृष्णा. विद्यापई माताजी हरि बोल. ओम नमो भगवते वासुदेवाय. अथ पंचदशोऽध्यायः पुरुषोत्तम योगः. श्री भगवान् उवाच. ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्. अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवादाः. अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके. न रूपमत्सेह तथोपलभ्यते नान्तो न चादिर्न सम्प्रतिष्ठा. अश्वत्थमेनं सविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः. तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी. निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्मुक्ताः सुखदुःखसंज्ञैः गच्छन्त्यमूढाः पदमव्ययं तत्. हरे कृष्णा. हरे कृष्णा. न तद्भासयते सूर्यो न शशांको न पावकः यद्गत्वा न निवर्तन्ते तद्धामा परमं मम. ममैवांशो जीवलोके जीवभूतः सनातनः. मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति. शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धनिवाशयात्. श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च. अधिष्ठाय मनश्चायं विषयानुपसेवते. उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं. विमूढानानुपश्यन्ति
पश्यन्ति ज्ञानचक्षुषः। हरे कृष्ण। हरे कृष्ण। यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तो प्रकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यागतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि धारयाम्याहमोजसा पुष्णामि चौषधी सर्वा सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहम्। हरे कृष्ण। हरे कृष्ण। द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षर सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्य परमात्मेत्युदारता यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वर यस्मात्क्षरमतितोऽहम् अक्षरादपि चोत्तमा अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमम् यो मावेवम् असम्मूढो जानाति पुरुषोत्तमम् स सर्वविद् भजति माम् सर्वभावेन भारत इति गुह्यतमम् शास्त्रम् इदम् उक्तम् मया नघ एतद् बुद्ध्या बुद्धिमान् स्यात् कृतकृत्यश्च भारत। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तम योगो नाम पंचदशोऽध्यायः। ओम श्री कृष्णार्पणमस्तु। हरे कृष्ण। హరే కృష్ణ. రాజన్ భారీ చందుకోన్వ జిల్లా मस्त मस्त धन्यवाद मंदाकिनी माताजी, मधुमती माताजी, सौम्य माताजी आणि कमलाक्षताई प्रभूजी मस्त मस्त धन्यवाद तुमका. भगवत पुराण कोंकणी तर्फे नाव तुमका मस्त धन्यवाद दिसता. सो आता मी चौराष्टकमा रिसायटेशन आवच्या चौराष्टकमात सांगू येत असची 1 to 4 सुषमा शनी माताजी आणि 5 to 8 वर्ष अश्विनी शानबाग माताजी. तशी त्याचे ट्रान्सलेशन 1 to 4 सुकन्या नायक माताजी आणि 5 to 8 दीपा आचार्य माताजी. हरे कृष्ण. सुषमा शने माताजी. बिल्वमंगल ठाकुर रचित चौराष्टकम्. व्रजे प्रसिद्धं नवनीत चौरम् गोपागणानां चदुकुल चौरम् अनेक जन्मार्जित पाप चौरम् चौराग्रगण्यं पुरुषं नमामि चौराग्रगण्यं पुरुषं नमामि. श्रीराधिकायां हृदयस्य चौरं नवाम्बुदश्यामलकान्ति चौरम् पदाश्रितानां च समस्त चौरम् चौराग्रगण्यं पुरुषं नमामि चौराग्रगण्यं पुरुषं नमामि. अकिञ्चनीकृत्य पदाश्रितं यः करोति भेक्षुं पतिगेहहेनं तेनाप्यहो भीषणचौरयिद्रग् दृष्टश्रुतो वा न जगत्त्रयेऽपि दृष्टश्रुतो वा न जगत्त्रयेऽपि. यदीयनामपि हरत्यशेषं गिरिप्रसारानपि पापराशि
आश्चर्यरूपो ननु चौरयेद्र दृष्टश्रुतो वा न मया कदापि दृष्टश्रुतो वा न मया कदापि। हरे कृष्ण। हरे कृष्णा। अश्विनी शानबाग माता जी। हां सांगचो माताजी नादलरी हाँ बिल्कुल मंदाकिनी माता जी सांगाच ने अश्विनी शानबाग माताजी नातवे दिसतानाच मग हां सांगतो माता 1 मिनिट मंदाकिनी माता जी। हां ना अश्विनी शानबाग माता जॉइन जायची ओके हां सांगता 5 to 8 नव बाय। धनं च मानं च तथेन्द्रियाणि प्राणांश्च हत्वा मम सर्वमेव पलायसे कुत्र धृतोऽद्यचोर त्वं भक्तिधाम्नासि मया निरुद्ध छिन्नसि घोरं यमपाशबन्धं भिन्नसि भीमं भवपाशबन्धं छिन्नसि सर्वस्य समस्तबन्धं नैवात्मनो भक्तकृतं तु बन्धं मन्मानसे तामसराशि घोरे कारागृहे दुःखमये निबद्ध लभस्व हे चौर्हरे चिराय स्वचौर्यदोषोचितमेव दण्डम् वृजे प्रसिद्धं नवनीतचौरं गोपाङ्गनानां च दुकूलचौरम् अनेकजन्मार्जितपापचौरं चौराग्रगण्यं पुरुषं नमामि चौराग्रगण्यं पुरुषं नमामि कारागृहे वस सदा हृदये मदीये मद्भक्तिपाशादृढ बन्धना निश्चलसन् त्वां कृष्ण हे प्रलयकोटि शतान्तरेऽपि सर्वस्वचौर हृदया नहि मोचयामि सर्वस्वचौर हृदया नहि मोचयामि। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। श्री श्री चौराष्टकम की जय। बिल्व मंगल ठाकुर की जय। शील प्रपात की जय। शील गुरुदेव की जय। हरे कृष्ण माता। हरे कृष्ण। स्टार्ट करछो। हरे कृष्ण। वही शुरू कर माता जी। ओके। बिल्वा मंगल ठाकूर विरचित चौराष्टकाचे तात्पर्य श्लोक 1 ब्रजधामांतू लोण्या चोर म्हणून प्रसिद्ध जावन आशिल्ले आणि गोप्यांगेर अवंगल खंपील चोराले आश्रय घेतिलांगेले अनेक जीवितावधीन केल्लो पाप पुरा चोरतल तसलो चौराग्र गण्याक हांव नमन करता। श्लोक 2 कोण श्रीमती राधिकाले हृदय कंपली की कोण कळे पावसा मोडाचे जगजगपण खंपतकी
तागेल पादाश्रय घेतील मात्राक तागेल पुरा ताप आणि दुःख कमचित असल चौराग्रगण्याक हांव प्रणाम करता. श्लोक 3 तो तक शरण आयिल्ले भक्तांगेले वाट चुकोवन आणि भोंवडावन घेवन घर नातिले भिक्षुक करयता. तसल भयंकर चोराक ह्या 3 लोकांतू हांव खंय पडयनी जो खंय आयकनी. श्लोक 4 केवल तागेल नामस्मरण केलेल मात्राक पुरा पापा राशीचे व्हडली पर्वताची शुद्ध जावन वता. असल एक आश्चर्यकर अद्भुत चोराक हांव खंय पळयनी जो खंय आयकनी. हरे कृष्ण. हरे कृष्ण. श्लोक 5 तात्पर्य. हे देवा, मिगेल संपत्तू गौरव इंद्रिय जीवन आणि मिगेल सक्कड चोरी केलेल मागिरी आणि खंय म्हूण धांवत तू. हांव तुक मिगेल भक्ती मळेल दोरीन तू बांधून घाला. तुगेल संग म्हाका दितवे. श्लोक 5 हे देवा, यमराजाले भयानक पाश सोडयतलो. भीकर भौतिक अस्तित्व मळले पाश सोडयतलो आणि तू सर्वांगेले भौतिक बंधन सोडयतलो. जल्लरीची तुक्का तुगेले स्ವಂತ भक्तान बांधिलारी हे तुक्क सोडंगचे जायना. श्लोक 7 मिगेले सकडे खंपिल तसल चरा तुक्का हांव मिगेले हृदय मळले शोचनीय जैलांतू बांधून घाला. थंय मिगेले अज्ञान अंधकार निमित्त खंडापटी काळो कस आणि अत्यंत भयानक आसून तुवें मस्त काल थंय राबका जाता. तुगेल तसल चाराक हेंची समजल शिक्षा. आणि श्लोक 8 हे कृष्णा, मिगेले भक्ती पाश केदनकाई घट्टी जावन राबचे निमित्त तू केदनाय मिगेले हृदय मळले कारागृहांतू आसका जाता आणि हांव तुका कोटी कोटी वर्षांतू सोडयना. हरे कृष्ण. हरे कृष्ण. मस्त मस्त धन्यवाद. रिसाइटेशन केलेलं वर्ष सुषमा शणै माताजी, मंदाकिनी माताजी, तुमका मस्त मस्त धन्यवाद. सो तुमका आज सौभाग्य आशिल्लें 84 म्हणचे. मस्त मस्त धन्यवाद. तशीच सुकन्या नायक माताजी आणि दीपाचार्य माताजी, मस्त धन्यवाद. भारी जन तुम्ही पुरा जण भारी चंद कोण त्याचे अर्थ सांगले आणि रिसाइटेशन केले. सो मस्त मस्त धन्यवाद. हरे कृष्ण. सो आता मी आमगेल्या एकादशीचे भगवद्गीता पारायण स्टार्ट करूया. आता सुरू करचे पयशे फुडें मंगळाचरणमा गीता महात्म्य सांगू येत तसची सौम्य प्रभु माताजी. हरे कृष्ण. सौम्य माताजी तुम्ही सुरू करूया. हरे कृष्ण. ओम नमो भगवते वासुदेवाय. अथ गीताध्यानम्. गीताशास्त्रमिदं पुण्यं यः पठेत् प्रयतात् पुमान् विष्णु पदमवाप्नोति भयशोकादिवर्जितः. गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्म कृतानि च. मलनिर्मोचनं पुंसां जलस्नानं दिने दिने सकृद्गीताम्बसि स्नानं संसारमलनाशनं. गीता सुगीतकर्तव्या किमन्ये शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्मात् विनिष्कृता. भारतामृत सर्वस्वं विष्णोद्वक्रात् विनिष्कृतं. गीता गंगोदकं पीत्वा पुनर्जन्म न विद्यते. सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः. पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं मम महत्. एकं शास्त्रं देवकी पुत्र गीतम् एको देवो देवकी पुत्र एव. एको मंत्रस्य तस्य नामानि यानि कर्मापेकं तस्य देवस्य सेवा. हरे कृष्णा कृष्णा कृष्ण हरे हरे. हरे राम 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 हरे हरे. हरे कृष्ण. हरे कृष्ण. मस्त मस्त धन्यवाद सौम्य माताजी तुमका.
मस्त कशींची प्रति एकादशी याची म्हणून हांव तुमगेले निमगून घेता श्लोक संचाक आणि मंगळाचरण जावं गीता मात जावं संचाक तुमगेले सेवा दिवक म्हणून हांव तुमगेले निमगून घेता भगत पुराण कोंकणी तर्फे मस्त धन्यवाद स्वामी माताजी हरे कृष्ण सो आता आमी फर्स्ट अध्याय पारायण सुरू करूया भगवद्गीते फर्स्ट अध्याय सांगू येता आसाची 1 to 7 अचला आचार्य 8 to 14 आर्य आचार्य 15 to 21 स्फूर्ति पै माताजी 22 to 28 वैभवी नायक 29 to 35 वेदांत नायक 36 to 41 प्रतीक नायक आणि 42 to 46 धन्य आचार्य हरे कृष्ण अचला गंडी स्टार्ट करें हरे कृष्ण ओम श्री परमात्मने नमः श्रीमद् भगवद गीता अथ प्रथमोऽध्यायः अर्जुन विषाद योगः धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यामुपसंगम्य राजा वचनमब्रवीत् पश्येतां पाण्डुपुत्राणाम् आचार्यः महतीं च मूं व्यूढां द्रुपदपुत्रेण तव शिक्षेण धीमता अत्र शूरा महेश्वासा भीमार्जुन समायुधि युयुधानो विराटश्च द्रुपदश्च महारथा दृष्टकेतुशेखितानः काशीराजश्च वीर्यवान् पुरोजित् कुंती भोजश्च शैभ्यश्च नरपुंगवः युधामनुश्च विक्रांत उत्तमौजाश्च वीर्यवान् सौभद्रौ द्रौपदेयाश्च सर्व एव महारथा अस्माकं तु विशिष्टाये तानि बोध द्विजोत्तमा नायकाः मम सैन्यस्य सैन्यार्थं तान् ब्रवीमि ते हरे कृष्ण भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशास्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य संजनयन् हर्षन् कुरु वृद्धः पितामहः सिंहनादं विनद्योच्चे शङ्खं दद्मौ प्रतापवान् यतः शङ्खाश्च भैर्यश्च पणवानकगोमुखाः सहस्यैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवत् ततः श्वेतैर्हयैर्युक्ते महते स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्कौ प्रदध्मतुः हरे कृष्ण पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्कं भीमकर्माव्रतोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः प्रतिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक् सघोषोधार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन्
अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते। अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत। हरे कृष्ण। यावदेतान्निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहम् येतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षवः। संजय उवाच एवमुक्तो ऋषिकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतान् समवेतान् कुरुनिति तत्र पश्य स्थितान् पार्थ पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्ततः स्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टो विषीदन्निदमब्रवीत्। अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सं समुपस्थितं। हरे कृष्ण। तीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं शंसते हस्तात् त्वच्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो न पश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगजीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगा सुखानि च तैमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्रा तथैव च पितामहाः मातुला श्वशुरा पौत्राः शाला सम्बन्धिनस्तथा एतान् हन्तुमिच्छामि न तोऽपि मधुसूदन अपि त्रैलोक्यराजस्य हेतो किं न मही कृते। हरे कृष्ण। हरे कृष्ण। पापमेव स्वयदेशात् हत्वैतनातनायिना तस्मान्नरः वयं हन्तुं धातराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिना स्यम माधव। यद्यप्येते न पश्यन्ति लोभपः चेतसः कुलक्षयं कृतं दोषं मित्रदोह च पातकं कथं न ज्ञेयमस्माभिः पापादस्मानिवर्तितुं कुलक्षय कृतं दोषा प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्म सनातन
धर्मे नष्टे कुलं कृष्णं माधर्मो भवत्युतः अधर्माभिभव कृष्णा प्रदुष्यांति कुलश्रियः सृष्टु दुष्ट्वा दुष्टा सुवार्ष्णेय जायते वर्णसंकरः। हरे कृष्णा। हरे कृष्णा। संकरो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलघ्नानां वर्णसंकरकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुमा अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युस्तन्मे क्षेमतरं भवेत्। संजय उवाच एवमुक्त्वा अर्जुनः संख्ये रथोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। ओम श्री कृष्णार्पणमस्तु। हरे कृष्णा। हरे कृष्णा। हरि बोल। राजन भारी चंदुकोन वजिला। हरे कृष्णा। अचलाचार्य आर्याचार्य स्फूर्तिपै माताजी वैभवी नायक वेदांत नायक प्रतीक नायक प्रतीक देवा तू प्रॅक्टिस करे ना आम लायकून शिकयता तुका तशी लायकून प्रॅक्टिस कर देवा एवरी डे प्रॅक्टिस करी तर नापपी येता ओके अशी प्रति एकादशी यो ओके अशी प्रॅक्टिस करून आम तुका शिकयता तशीची लायकून प्रॅक्टिस करून यो धन्य आचार्य लायकून सांग ओके देवा काय प्रॉब्लेम ना तो नेक्स्ट करताना एवरी डे शिक कळवा आम्हाला की काय प्रॉब्लेम ना ओके शिकता येतं ना ओके एवरी डे ओके सुकन्या माताजी तुमगे लांब शिकयतस ना मस्त धन्यवाद सुकन्या माताजी अशी तुमची शिकयाची पुत्ता प्रति एकादशी यो देवा ओके हरे कृष्णा हाँ मस्त मस्त धन्यवाद पुराजनक भगवत परायण कोकणी तर्फे ना मस्त धन्यवाद देता आता मी दोन्ही चॅप्टरावरच्या सो दोन्ही चॅप्टर सांगूया तसंची प्रतिभा नायक आणि टीम हरे कृष्णा माताजी हरे कृष्णा आम्ही आज दोन्ही चॅप्टर वाजिता सती प्रति हंतु एकादशींतु आमकां तुम्ही अवकाश दिता सती ताका आमी धन्यवाद सांगता सती 1 to 6 शैराकिणी 7 to 12 ज्योति भट्ट 13 to 18 शांति पै 19 to 24 प्रभा कामत 25 to 30 सुधा कामत 31 to 36 गायत्री नायक 37 to 42 रश्मि पै 43 to 48 राजश्री पै 49 to 54 अन्नपूर्णा नायक 50 to 60 श्रीदेवी नायक 61 to 66 मयूरी नायक 67 to 72 सुप्रभा पै ओम कृष्ण परमात्मने नमः। अथ द्वितीयोऽध्यायः सांख्ययोगः। संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच उतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन। क्लैम्यमास्मगमः पार्थ नैतत्त्वयुपपद्यते शूद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तप।
अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन। अनम्यूट केलं ना ना ऐकत असं तुम्ही आता म्यूट केलंय. गुरुर्महत्वा हि महानुभावान् श्रेयो भोक्तुं पैक्षमपि हलोके हत्वार्थकामास्तु गुरुनिहैव भुञ्जीय भोगारुधिरप्रदिग्धान् न चैत्वदिद्मः कतरन्नो गरियो यद्वा जयेम यदि वा न जयेयुः याने महत्वा न जीजीविषामः तेव स्थिता प्रमुखे धार्तराष्ट्राः। जय श्री हरे कृष्ण। कार्पण्य दोषोपहत स्वभावः पृच्छामि त्वां धर्म सम्मूढ चेताः यच्छ्रेयसान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधिमां त्वां प्रपन्नम् न हि प्रपश्यामि मामापनुद्यात् यच्चोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमा वसपत्नं वृद्धम् राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेश परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश भाससे गतासु न गतासूंश्च नानुशोचन्ति पंडिताः न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतं परम्। हरे कृष्ण। हरे कृष्ण। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तर प्राप्तिः धीरस्तत्र न मुह्यते। मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुख दुःखदाः आगमापायिनो नित्या सांस्थितिक्षस्व भारत। यम्येन व्यतयन्ते ते पुरुषं पुरुषर्षभ समदुःख सुखं धीरं सोमृतत्वाय कल्पते। नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः कनयो सत्वदर्शिभिः। अविनाशि तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति। अन्तवन्त इमे देहा नित्यशोक्ता शरीरिणः अनासेनो प्रमेयस्य तस्माद्युध्यस्व भारत। हरे कृष्ण। हरे कृष्ण। येनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते। न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः। अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। वेदा विनाशिनं नित्यं ययेनमजमव्ययं कथं स पुरुषः पार्थ संघायत् घातयति हन्ति। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यानि संयाति नवानि देहि। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः। अच्छेद्योऽयमदाह्योऽयं न क्लेद्यो शोष्य एव च
नित्य सर्वगतः स्थाणु अचलोऽयं सनातनः। हरे कृष्ण। हरे कृष्ण। अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि। अत चैनं नित्यजातं नित्यं वा मन्यसे व्रतं तथापि त्वं महाबाहो नैवं शोषितुमर्हसि। जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृत्युस्य च तस्मादपरिहार्ते परिहार्येते न त्वं शोषितुमर्हसि। अवक्तादीनि भूतानि वक्तमद्यानि भारत अवक्त्यनिदानानेव तत्र का परिदेवना। आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद् वदति तदैव चान्यः आश्चर्यवचैनमन्यः शृणोति श्रुत्वापेन वेदना चैव कश्चित्। देहि नित्यमवध्योऽयं देहि सर्वस्य भारत तस्मात् सर्वाणि न त्वं शोषितुमर्हसि। स्वधर्ममपि चावेक्ष्य नाविकम्पितुमर्हसि। धर्म्याद्धि युद्धात् श्रेयो न क्षत्रियस्य न विद्यते। यद्रक्षया चोपपन्नं स्वर्गद्वारमुपावृतम् सुखिनः क्षत्रिया पार्थ लभन्ते युद्धमीदृशम्। अत चेत्त्वामिमं धर्म्यं संग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि। अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् सम्भावितस्य च कीर्ति मरणादतिरिच्यते। यादृणादुपरतं मत्स्यन्ते त्वां महारथा येषां च त्वं बहुमतो भूत्वा हरे कृष्णा। हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्माद्युतिष्ठ कौन्तेय युद्धया कृतनिश्चया सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमाव्याप्स्यसि। एषा ते विहिता सांख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि। नेहा विक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य जायते महतो भयात्। व्यवसायात्मिका बुद्धिः एकेह नन्दन बहुशः साहान्यदाश्च बुद्धयो व्यवसायिनः। यामिमां पुष्पितां वाचं प्रवन्द्यते विपश्चितः वेदवादारत पार्थ नान्यदस्ति इति वादिनः। कामात्मानः स्वर्गपराः जन्म कर्म फलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तया प्रहृतचेतसां व्यवसायात्मिका बुद्धिः समादौ न विधीयते। त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन
निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानर्थ उदापपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भुः मा ते सङ्गोऽस्त्वकर्मणि योगस्थ कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्धसिद्ध्यो समो भूत्वा समत्वं योग उच्यते। हरे कृष्ण। हरे कृष्ण। दुरेणाह्यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धो शरणमन्विच्छ कृपणाः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्माद्योगाय यज्ञस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्ध विनिमुक्ता पदं गच्छन्त्यनामयम् नामयम् यदा ते मोहकलिलं बुद्धिर्वती तरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुति विप्रतिपन्ना ते यदा स्वशक्ति निश्चला समाधावाचला बुद्धि तदा योगमवाप्स्यसि। अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितधिं किं प्रभाषेत किमासीत व्रजेत किम्। हरि ओम्। श्री भगवानुवाच प्रजाहाति यदा कामान् सर्वान् पार्थः मनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्रानभिस्नेहः तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमादीनि हरन्ति प्रसभं मनः। हरि तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गाः सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषावियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवैशैर्विधेयात्मा प्रसादामधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते। हरे कृष्ण। हरे कृष्ण। नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभवैत शान्तिः अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञानां वायुर्नावमिवाम्बसि तस्माद्यस्य महाभावो निग्रहीतानि सर्वशः इन्द्रियार्थेभ्यः
तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागृति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुने अपूर्यमाणामचलं प्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामयं प्रविशन्ति सर्वे सशामाप्नोति न कामकामी विहाय कामान्य सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कार स शान्तिमधिगच्छति येषां ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणं रक्षति। ॐ तत्सत् श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। हरे कृष्णा। हमको अवकाश दिलेला का भरती भरती धन्यवाद। हरे कृष्ण। हरे कृष्ण। हरे कृष्ण। तुमको मस्त मस्त धन्यवाद प्रति एकादशी येताची तुमको पुरा जन धन्यवाद हाँ प्रति एकादशी प्रतिभा नायकांची मेत्ताची तुम्ही तुमको मस्त धन्यवाद भगवत पुराणा कोंकणी तर्फेन अशी प्रति एकादशी येयाची आमकां श्रवण करच्याक तुम्ही आमकां मया दियाचे मम मोका दियाची सो तुम्ही अशी तुमगेल सेवा कंटिन्यू कराची म्हणून कृष्णाला मागून घेता। हरे कृष्ण। हरे कृष्ण। सो आता मी माताजी तुम्ही म्यूट झाल्याची सच ओ सॉरी आता मी तिन्ही चॅप्टरावरच्या 1 to 7 सुकन्या नायक माताजी, 18 to 14 गीता नायक माताजी, 15 to 21 शोभा माताजी, 22 to 28 अजय भागवत प्रभुजी, 29 to 35 श्यामला माताजी, 36 to 43 सुमिता भट्ट माताजी। हरे कृष्णा। सुकन्या नायक माताजी तुम्ही शुरू करियत। हरे कृष्णा। ओम श्री परमात्मने नमः। अथ तृतीयोऽध्यायः कर्मयोग। अर्जुन उवाच ज्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम्। न कर्मणामनराम नैष्कर्म्यं पुरुषोऽश्नुते न च संन्यस्सनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते ह्यवशः कर्म सर्वः प्रकृतिर्जैर्गुणैः। कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियैः कर्मयोगं मस्तकः स विशिष्यते। हरे कृष्णा। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते
न प्रसिद्धेदकर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर सह यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वम् एषवोऽस्त्विष्टकामधुक् देवान् मा भवयता तेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ इष्टान् भोगान् वो देवा दास्यन्ते यज्ञभाविताः तैर्दत्तान् प्रदायेभ्यो यो भुङ्क्तेस्तेन एव सः यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जन्ते ते त्वघं पापा ये पचन्त्यात्मकारणात् अन्नाद् भवन्ति भूतानि पर्जन्यादन्न संभवः यज्ञाद् भवति पर्जन्यो यज्ञ कर्म समुद्भवः। हरे कृष्ण। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अघायुरिन्द्रियारामो मोघं पार्थ स जीवति यस्त्वात्मा रतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृते नार्थो न कृत्स्नेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः कर्मण्यैव हि संसिद्धम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते। हरे कृष्ण माता। हरे कृष्ण। न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किंचन नानवाप्तम् अवाप्तव्यं वर्त एव च कर्मणि यदि हैयं न वर्तेयं जातु कर्मण्यतन्द्रिता मम वर्तानुवर्तन्ते मनुष्या पार्थ सर्वशः उत्सिदेयुरिमे लोका न कुर्यां कर्म चेदहम् शङ्करस्य च कर्ता स्याम् उपहन्यामि मां प्रजा सक्ता कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस्तथा सक्तश् चिकीर्षुर्लोकसङ्ग्रहम् न बुद्धिभेदं जनयेत् अज्ञानं कर्म संगिनम् जोषयेत् सर्वकर्माणि विद्वान् युक्त समाचरन्। प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तो महाभावो गुणकर्म विभागयो गुणागुणेषु वर्तन्त इति मत्वान् सज्जते। हरे कृष्ण। श्यामला माताजी। सारे
प्रकृतेर्गुणसम्मूढा सज्जन्ते गुणकर्मसु तान् प्रश्नविदो मन्दान् प्रश्नविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्यात्मात्मचेतसा निराशिर्निर्ममो भूत्वा युध्यस्वाभिविगतज्वरः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवा श्रद्धावन्तो अनुसूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये त्वेतद् अभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढात्मा विद्धि नष्टान चेतसः सदृशं चेष्टते स्वस्य प्रकृतिर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्येन्द्रियास्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्न वशमागच्छेतौ ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुण परधर्मात्सु अनुष्ठितात् स्वधर्मे निधनं श्रेय परधर्मो भयावहः। हरे कृष्ण। अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापैश्चरति पूरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः। श्रीभगवानुवाच काम एष क्रोध एष रजो गुणसमुद्भवः महाशनो महापाप्मा विद्येनमिह वैरिणम् धूमेनाव्रियते वह्निर्यथादर्शो मलेन च यथोल्बेनावृतो गर्भस्तथा तेनेदमावृतम् आवृतै ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पुरेणानलेन च इन्द्रियाणि मनो बुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनम् तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजहिह्येन ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुर् इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिर् यो बुद्धेः परतस्तु सः एवं बुद्धेः परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम्। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगो नाम तृतीयोऽध्यायः। ओम श्रीकृष्णार्पणमस्तु। हरे कृष्णा। हरे कृष्णा। हरि बोल। भारी चंद कोण सांग पुराजांना 3rd चॅप्टर सुकन्या माताजी, गीता नायक माताजी, श्यामला माताजी, सुमिता भट माताजी आणि पूरा रेग्युलर रिसाइटर प्रति एकादशी का चुक्कनशी अत्ताची मस्त इंटरेस्ट हारी कृष्णा हे सेव करता असची सो शी प्रति एकादशी का म्हण निमून घेत हांव तुमगे लागी तशींची शोभा माताजी तुमकां हांव निमून घेता प्रति एकादशी तुम्ही येव का म्हणून। हरे कृष्णा। शोभा माताजी एवरी एकादशी एवरी हे ऑपॉर्च्युनिटी म्हाका आयला जी खुशी जाल्ले। थँक यू। जय माताजी। एवरी एकादशी तुमकां ऑपॉर्च्युनिटी दिताची भगवत पुराणा कोंकणीतांनी सो प्लीज ताजी तुम्ही सदुपयोग करून घेयाची। हरे कृष्णा। हरे कृष्ण। हा तशीची आज अजय भागवत प्रभुजी तांणी येणी आशिल्ल्याची ताजे बदलाक कमलाक्ष प्रभुजी आशिल्ल्याची तुम्ही प्रति एकादशी येऊ का श्लोक वाजून येयाची आणि प्रतिदी प्रति नाही जरी केलो पटी येऊ येऊन तशी प्रभुजी आमगेलो तो मस्त गुण आसाची सो प्रभुजी मुखार येऊ का
श्लोकासांच्या क्रमणावर निवडून घेता. हरे कृष्ण. तशी आम्ही आता 4 चॅप्टरावरच्या ह्या श्लोका सांगू येतसाची 1 to 7 लीलापै माताजी, 8 to 14 आश्रता प्रभु माताजी, 15 to 21 शांति शानभाग माताजी, 22 to 28 कलावती अवधानी माताजी, 29 to 35 भव्या पै माताजी, 36 to 42 राजेश महाले प्रभुजी. हरे कृष्णा. लीलापै माताजी तुम्ही शुरू करियत. ओम कृष्ण परमात्मने नमः. चतुर्थोऽध्यायः ज्ञानकर्म संन्यास योगः. श्री भगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वान्मनवे प्राह मनुरिक्त्वा कवे ब्रवीत्. एवं परंपरा प्राप्तम् इमं राजर्षयो विदुः. सकाले नेह महता योगो नष्ट परन्तप. स एवायं मया तेद्य योगः प्रोक्तः पुरातनः. भक्तोऽसि मे सखा चेति रहस्यं एतदुत्तमम्. अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः. कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिति. श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन. तान्यहं वेद सर्वाणि न त्वं वेत्त परन्तप. अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन्. प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया. यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्. हरे कृष्णा. परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे. जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः. त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन. भूतरागभयक्रोधा मन्मया मामुपाश्रिता. बहवो ज्ञानतपसा पूता मद्भावमागताः. ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्. मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः. काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः. क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा. चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः. तस्य कर्तारमपि मां विद्य कर्तारमव्ययम्. न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा. इति मां योऽभिजानाति कर्मभिर्न स बध्यते. शांती शानभाग माताजी. मेरे ऐकल वे वै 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 ऐकल मेल बी नेटवर्क प्रॉब्लम अस्किन अदेकोनु कळना. ना ना क्लियर ओके थँक यू. हरे कृष्णा. हरे कृष्णा. हाँ संघर्ष माताजी. एकच मिनिट. एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वे पूर्वतरं कृतं. किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः. तत्ते कर्म प्रवक्ष्यामि
यज्ञात्वा मोक्षसे शुभात् कर्मणो ह्यपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्य कर्म यः पश्येत् कर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नः स कर्मकृत् यस्य सर्वे समारम्भा कामसङ्कल्पवर्जिता ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधा त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रय कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीयत चित्तात्मा त्यक्त सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्। हरे कृष्ण। यदृच्छात् लाभसन्तुष्टो द्वन्द्वातीतो विमुत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यति गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरत कर्म समग्रं प्रविलीयते ब्रह्माणर्पणं ब्रह्म हविब्रह्माग्न ब्रह्मणाहुतम् ब्रह्मेव तेन गन्तव्यं ब्रह्म कर्मा समाधिना देवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्रादीनिन्द्रियाणेन संयमाग्निषु जुह्वति शब्दादीन् विषयानन्य इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रवयज्ञास्तपो यज्ञा योगयज्ञास्तथा परे स्वाध्याय ज्ञानयज्ञा यतः चित्रवता हरे कृष्ण। भव्या माता जी। हरे कृष्ण। अपने जुहति प्राणं प्राणे पानं तथा परे प्राणापान गति रुद्ध्वा प्राणायाम परायणाः अपरे नियताहारः प्राणान् प्राणेषु जुहति सर्वेऽपेते यज्ञविदो यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनं नायं लोकोऽस्त्ययज्ञस्य कुतोऽन्यः कुरु सत्तमा एवं बहुविधा यज्ञा वितात्ता ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद्यज्ञात् ज्ञानयज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तस्तदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यास्यात्मन्यतो मयि। हरि ओम। हरे कृष्ण। अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव रजिनं सन्तरिष्यसि यथैधांसि समिद्धोऽग्निः भस्मस्सात् कुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मस्सात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परं संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञश्चात् श्रद्धानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परः न सुखं संशयात्मनः
योग संन्यस्य कर्माणं ज्ञान संचिन्न संशयन् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मात् ज्ञान संभूतं रस्तं ज्ञानासीनात्मनः चित्वैनं संशयं योगम् आतिष्ठोतिष्ठ भारत ओम तत्सत इति मद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानयोगो नाम चतुर्थोऽध्यायः। हरि ओम। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण. मस्त मस्त धन्यवाद राजेश माले प्रभूजी. तुम्ही प्रति एकादशी येताची अशी प्रति एकादशी येऊन तुम पारायण करता म्हणून हनीमून घेता. भगवत पुराण कोंकणी तर्फे तुमको मस्त धन्यवाद देता. तशी लीला पै माताजी, आशलता प्रभु माताजी, शांती शानभग माताजी, कलावती अवधानी माताजी, पुरा प्रति एकादशी तुम्ही येताची अशीच प्रति एकादशी तुम्ही येऊन तुमगे सेव दिवका म्हण हांव तुमकां निमगून घेता भगवत पुराण कोंकणी तर्फेन. तशी दिव्या पै माताजी तुम्ही प्रति एकादशी येवका म्हण हांव तुमगेला निमगून घेता. प्रति एकादशी तुमकां पुराजन येताची पठण करताची आम श्रवण करचे मौका दिताची तुमको मस्त मस्त धन्यवाद भगवत पुराण कोंकणी तर्फेन. सो हरे कृष्ण. सो आता मी पंचा चॅप्टर येत हे करूया. टीम तांगेल घेऊन येताची सीवी कामत प्रभुजी आणि तांगेल टीम. हरे कृष्ण प्रभुजी. हरे कृष्ण. डॉक्टर सीवी कामत मामू मीटिंग अंतसची तशी जाल्ली निमतीन हांव सांगतास. चॅप्टर 5 श्लोका 1 to 6 रामनाथराव प्रभुजी, 7 to 12 रामनाथ किणी प्रभुजी, 13 to 18 अरुणा माताजी आणि गोपाल प्रभुजी, 19 to 24 संध्या कामत माताजी, 25 to 29 हांव सांगतास. सो रामनाथराव माताजी. ओम श्री परमात्मने नमः. अथ पंचमोऽध्यायः संन्यासयोगः. अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेययेतयोरेकं तन्मे ब्रूहि सुनिश्चितम्. श्रीभगवान् उवाच संन्यासकर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते. ज्ञेय स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते. सांख्ययोगौ पृथग्भाला प्रवदन्ति न पंडिता एकमप्यास्थित सम्यक् उभयोर्विन्दते फलम्. यत्साङ्ख्यै प्राप्यते स्थानं तद्योगैरपि गम्यते. एकं सांख्यं च योगं च यः पश्यति स पश्यति. संन्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति. हरे कृष्ण. रामनाथ किणी प्रभुजी. हरि ओम. रामनाथ किणी प्रभुजी. आसक्तने हाँ तने असची तंग म्यूट यांक अनम्यूट करा म्हणा. अनम्यूट रामनाथ किणी प्रभुजी अनम्यूट कराची. सांगताच वतानी. हरि ओम. वापस म्यूट चली तने. रामनाथ किणी प्रभुजी प्लीज अनम्यूट करा. अनम्यूट कराची. हरि ओम. आम्ही सांगता माताजी.
जली अनम्यूट केलं. हरि ओम. नेटवर्क प्रॉब्लम थी. प्रभू संघर्षी. रामनाथ केडी प्रभुजी, तुम्ही वॉइस. हरे कृष्ण. शुभ माताजी तुम्ही सांगताच वा. हरि ओम. योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रिय सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते नैव किंचित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् पठन् जिघ्रन् अस्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् ग्रहणन् उन्निशन्निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याध्याय कर्माणि संगं त्यक्त्वा करोति य लिप्यतेन स पापेन पद्मपत्र मिवाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिन कर्म कुर्वन्ति संगं त्यक्त्वात्मशुद्धये युक्त कर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्टिकीम् अयुक्त कामकारेण फले सक्तो निबध्यते. हरे कृष्णा. हरे कृष्णा. हरे कृष्णा. सर्वकर्माणि मनसा संन्यास्यास्ते सुखमसि नवद्वारे पुरे देहि नैव कुर्वन् न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलं संयोगं स्वभावस्तु प्रवर्तते नादते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेन वृतं ज्ञानं तेन मुह्यन्ति तवः. हरे कृष्णा. हरे कृष्णा. ज्ञानेन तु अज्ञानं तेषां नाशितम् आत्मनः तेषाम् आदित्यवज्ञानं प्रकाशयति तत्परं तद्बुद्धयस्तत्आत्मानस्तन्निष्ठस्तास्तत्परायणः गच्छन्ति अपुनरावृत्तिं ज्ञाननिर्धूतकल्मषः विद्याविनया सम्पन्ने ब्राह्मणे गविहस्तिनि शुनि चैव श्वपाके च पंडितः समदर्शिनः. संध्या कामत माताजी. हरि ओम. इहैतैर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रहृष्येत् प्रियं प्राप्य नोद्विचेत् प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखम् स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते. ये हि संस्पर्शजा भोगाः दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः योऽन्तः सुखोऽन्तरारामः तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति. हरे कृष्ण. हरे कृष्णा. लभन्ते ब्रह्म निर्वाणं ऋषय क्षीण कल्मषा
छिन्नद्वैधा यथात्मानः सर्वभूतहिते रताः कामक्रोधविमुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुचैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतीन्द्रियः मनो बुद्धिः मुनिर्मोक्षपरायणः विगत्तेजा भयक्रोधो य सदा मुक्त एव सः भोक्तारां यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मसन्न्यासयोगो नाम पंचमोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। चॅप्टर 5 सांगूक चान्स दिलेला भगवद्गीता कोंकणी पुराणाक धन्यवाद। श्लोक 1 to 6 सांगिले रामनाथराव, 7 to 12 सांगिले रामनाथराव प्रभुक, 13 to 18 अरुणा माताजी आणि गोपाल प्रभुक, 19 to 24 सांगिले संध्या कामत माताजीक, पुराजनाके डॉक्टर विठ्ठलदास कामत प्रभुले पर जावनु धन्यवाद सांगतस। हरे कृष्णा। हरे कृष्णा। तुमको मस्त धन्यवाद माताजी। प्रति एकादशी का टीम घेऊन येताची प्रभूजी मस्त धन्यवाद। तशी संध्या माताजी खुशी जाल्या सांत तांगेल दुवे घेऊन चरडा घेऊन बसलीची सामी कसं की सांगता ताजे भाषण। सो प्लीज तांग शिकय अशी संध्या माताजी श्लोक मस्त इंटरेस्ट असं त्या चरडाक। सो मस्त मस्त धन्यवाद। सो आता मी संची चॅप्टर आणि 7 चॅप्टर ह्या 2 चॅप्टर मंदाकिनी माताजी हानी तांगेल टीम घेऊन येत तसची। हरे कृष्ण मंदाकिनी माताजी, दंडवत प्रणाम। हरे कृष्ण। हरे कृष्ण माताजी, दंडवत प्रणाम माताजी। हरे कृष्ण। हे पुरुषोत्तम मासाचे पद्मिनी एकादशीक तुम सर्वांक हार्दिक हार्दिक स्वागत असं आणि भगवत पुराण कोंकणी टीमाक बरती हांव धन्यवाद सांगता। आमकां हे एक संदर्भ वदगुसून दिल खातीर। आता 6th अध्याय ध्यान योग आणि आम्ही 7th अध्याय ज्ञान विज्ञान योग सांगता ती। पंच अध्याय मध्यमती शणे 1 to 6, शोभाकिनी 7 to 12, गायत्री कामत 13 to 18, दीपा शणे 19 to 24, नंदिता पै 25 26, लक्षण्या 27, प्रियाकिनी 28 to 33, पूर्णिमा शणे 34 to 40, पूनम किणी 41 to 47। तशींची चॅप्टर 7 कल्पनाराव माताजी बिझी असती सो त्यांगेल 1 to 6 हांव सांगता। गीता पै माताजी 7 to 12, रश्मी नायक 13 to 18, सुजाता प्रभु 19 to 24, लास्ट 25 to 30 सांगता। हरे कृष्णा। मधुमती माताजी तुम्ही स्टार्ट करेत। हरे कृष्ण। हरे कृष्णा। ओम नमो भगवते वासुदेवाय। अथ षष्ठोऽध्यायः ध्यानयोगः। श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः यं सन्न्यासमिति प्राहुर्योगं तं विद्धि पाण्डव न ह्यस्य सन्न्यस्तसङ्कल्पो योगी भवति कश्चन आरुरोक्षन्मुनेर्योगं कर्म कारणमुच्यते योगारूढस्य तस्मै वा शमः कारणमुच्यते यदा हीनेन्द्रियार्थेषु न कर्मस्वनुजश्चते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उद्धरेदात्मनात्मानं नात्मानैमवसादयेत् आत्मैव ह्यात्मनो बन्धुर् आत्मैवारिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत्। हरे कृष्ण।
हरे कृष्णा जितात्मना प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी शमलोष्टाश्मकाञ्चनः सृहन्मित्रारुदासीनम् अद्यस्य द्वेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा निराशीरपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नाथुश्रितं नातिनीचं शैलाजिनकुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये। हरे कृष्णा। हरे कृष्ण। समं कार्यशिरो ग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारी व्रते स्थितः मनसंयममच्चित्तो युक्त आसीत मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संसामधिगच्छति नात्यश्नतस्तु योगोऽस्ति न चैकान्तमनश्नतः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मनैवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा। हरे कृष्ण। हरे कृष्ण। यथा दीपो निवातस्थो निगते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकं यत्तत् उद्विग्राह्यमतीन्द्रियं वेत्ति यत्तिवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्योद्धा दुःखसंयोग वियोगं योगसंज्ञितं स निश्चयेन योक्तव्यो योगो निर्विण्णचेतसा संकल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनस्सैवेन्द्रियग्रामं विनियम्य समन्ततः। हरे कृष्ण। हरे कृष्णा। शनैरुपरमेद् बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चित् अपि चिन्तयेत् यतो निश्चलति मनश्चञ्चलमा अस्थिरं ततस्ततो नियम्यैतद् आत्मन्येव वशं नयेत्। हरे कृष्णा। हरे कृष्णा। प्रशांत मनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतम अकल्मषम्। हरे कृष्णा। हरे कृष्णा। युञ्जन्नेवं सदात्मानं योगी विगत
कल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजते कत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपमेन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः सामेन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम्। हरे कृष्ण। हरे कृष्ण। चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढम् तस्याहं निग्रहं मन्ये वायोरिव सदुष्करम्। श्रीभगवानुवाच असंशयं महाभावो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंयं तात्मना योगो दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः। अर्जुन उवाच अयति श्रद्धयोपेतो योगाचलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कच्चिन्नो भयविपृष्ट छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाभावो विमूढो ब्रह्मणा पति एतन्मे संशयं कृष्ण चेतुमर्हस्य शेषतः त्वदन्यः संशयस्यास्य चेतानाह्युपपद्यते। श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। हरे कृष्ण। हरे कृष्ण। प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समाः शुचीनां श्रीमतां गेहे योगभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोको जन्म यदीदृशम् तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषः अनेकजन्म संसिद्धः ततो याति परां गतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां स मे युक्ततमो मतः। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां
योगशास्त्रे श्रीकृष्णार्जुन संवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण। ओम नमो भगवते वासुदेवाय। अथ सप्तमोऽध्यायः ज्ञान विज्ञान योगः। श्री भगवानुवाच मय्यासक्तमना पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेहं सविज्ञानम् इदं वक्ष्याम्य शेषतः यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यम् अवशिष्यते। मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेति तत्त्वतः। भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहंकार इति यं मे भिन्ना प्रकृतिरष्टधा अपरेयमितस्त्वान्यां प्रकृतिं विद्धि मे परां। जीवभूतां महाबाहो ययेदं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय। अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा। हरे कृष्ण। हरे कृष्ण। मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय, मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय प्रभास्मि शशि सूर्ययोः, प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु। पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ, जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम्, बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम्। बलं बलवतां चाहं कामरागविवर्जितं, धर्मविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा राजसास्तमसाश्चये, मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि। हरे कृष्णा। हरे कृष्णा। त्रिभिर्गुणमयैर्भावैर्येभिः सर्वमिदं जगत् मोहितं नाभिजानाति माम् एभ्यः परमव्ययम्। दैवी हि एष गुणमयी मम माया दुरत्यया, माम् एव ये प्रपद्यन्ते मायाम् एतां तरन्ति ते। न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः, मायया प्रहृता ज्ञाना आसुरं भावमाश्रिताः। चतुर्विधा भजन्ते मां जना सुकृतिनोऽर्जुन, आर्तो जिज्ञा सुरर्थार्थी ज्ञानी च भरतर्षभा। तेषां ज्ञानी नित्ययुक्ता एकभक्तिर्विशिष्यते, प्रियो हि ज्ञानिनोऽर्थार्थम् अहं स च मम प्रियः। उदाराः सर्व एवैते ज्ञानी त्वात्मैव मे मतम्, आस्थिताः स हि युक्तात्मा माम् एव नुत्तमां गतिम्। हरे कृष्णा।
सुजाता प्रभु माताजी. हरे कृष्णा. बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेव सर्वमिति समहात्मा सुदुर्लभः कामैस्तैस्तैरतज्ञानः प्रपद्यन्ते न्यदेवताः तं तं नियममास्ताय प्रकृत्या नियता स्वया यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विददाम्यहम् सतया श्रद्धया युक्तः तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान् अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसाम् देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते माम बुद्धयः परं भावमजानन्तो ममाव्ययमनुत्तमम्. हरे कृष्ण. हरे कृष्णा. नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलं साधिभूताधिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः. ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा. आजी पठन केल्याने मधुमती माताजी ॲज युजल तुम्ही बत्तीचंद कोण सांगता ती. शोभा माताजी तुम्ही वरे बारचंद कोण सांगलाय. गायत्री माताजी तुम्ही प्रॅक्टिस सेक्शनवर आहे त्या दिवशी गेस्ट वर तुम्ही येऊन अटेंड जाऊन प्रॅक्टिस सेक्शनवर आली ती आज वर बारीचंद कोण सांगला. दीपा माताजी ॲज युजल तुम्ही शॉपांत सरवर चंद कोण सांगला. नंदित आणि लक्षण्या दोन्ही तुम्ही दोघांना चंद कोण सांगला देवा. प्रीतिकिनी माताजी बरती इम्प्रुव्हमेंट असतं बारी आहे पर मिस्टेक असं सांगता असं तुम्ही. पूर्णिमाच्या नाही ॲज युजल बरती चंद कोण सांगतात पूनम किनीवर आहे आणि कल्पनाराव माताजी काही फंक्शन केली काही तो कोण वाजेल तुम्ही. थँक्यू सो मच. हा वाजे कॉमेंट लेखील तुम्ही गेलाय. आणि गीताबाई माता चंदकोण ड्रेस करून आयली आज तुम्ही बारी चंद दिसता आशिल्ली. आणि रश्मी नाईक माताजी बरती आजकाली सिक्कापट्टे बारी चंदकोण सांगता सुपर म्हणता पडत तशी कधी मिस्टेक ना अशी सांगता असत रश्मी नाईक माताजी. थँक्यू सो मच. सुजाता प्रभू माताजी फर्स्ट कोण बारी एक्सपर्ट दिसता असत ती. हरे कृष्णा. सो ओवर टू यू विद्या माताजी. हरे कृष्णा मंदाकिनी माताजी तुम्ही टीम पूरा एक्सपर्ट कसने न्यून करचाना सो कृष्णादय ना पुराजन भारी चंदुकोन पठन करताची तुम्ही तशी तांका यामय करताची ट्रेन करताची तुम्ही पुरा तुम्हाला ध्यान दिताची तांनी तशी तांगेल तिला एफर्ट घालताची. सो दोग जणले हाजे निमित्त इतले चंद जात असतात. सो अशी मुखारी तुम्हाला टीम अनेकही चंदाय रीतीर सांगून कृष्णाने सेव कर का म्हणून हांव निमून घेत असं. तुमका मस्त मस्त धन्यवाद मंदाकिनी माताजी. भगवत पुराण कोंकणी तर्फे. हरे कृष्णा. आता मी 8 अध्यायावच पशपुढे माया माताजी का हँड ओव्हर करचे पशपुढे हांव थोडे अनाउन्समेंट आसा सांगता. सो फाई सकाळी 6:30 गंटल्यागी जपा सेशन आसा जपा टॉक आसा. हिज ग्रेस डॉक्टर विश्वरूप प्रभुजी हांनी जपा टॉक दिता आसाची. सो पुरा जाणां ताका येवका म्हणून निमून येता आसा. जपा टॉक आसा तशींची जप हे करताची ऑल राउंड. तुमकां कितले जप करका की तुम्ही तितले कर येता. 1 कोरून उठा येता 2 कोरून उठा तुमकां कितले का जेवका की तशी भाग घेयाचे जपा सेशनाक. आणि ते जपा टॉक आणि मस्त सिनियर डिवोटी डॉक्टर हिज विश्वरूप प्रभुजी हांनी. सो तुम्ही पुरा जाणां येवका म्हणून निमून घेता. तशींची 10 घंट्याक आमगे इंडिया टाइम 10 घंट्याक
पुरुषोत्तम मासा स्पेशल सेशन टॉपिक कसं म्हणल्यार 84 कामांचे वर्स 3rd आणि 4th स्पीकर हर ग्रेस ब्रजगोपी माताजी. सो ह्या तुम्ही पळोवच्या येवका. तुळशी पूजा जाता तशीच ह्या 84 कामाचे ताजे अर्थ कसं नाही म्हणून अर्थ करच्या काही तुम्ही येवका. पुराजन येवका म्हणून हांव निमगून घेता. हरे कृष्णा. तशीच वरल्यान तशीच आमगेले सोमारा बुधवारा आणि शुक्रारा सुबोध गीता सुबोधिनी सेशन चलता. सो आता 15 अध्याय स्टार्ट जाता. सो सोमार दाखून सो प्लीज पुराजन येवका म्हणून हांव निमगून घेता. सिनियर डिवोटी येताची आमकां सांगून दिवच्याक भगवद्गीता बगे पारायण करताच आमी सांगून. बट ताजे अर्थ कसं नसता म्हणटा ताजे अर्थ जावन कोण आमी पारायण केल्यार तो आनीकय लायक रितीन आमी करूं येता तें पठण म्हणून हांव लेखता. सो पुराजना हांव रिक्वेस्ट करता. पुराजना नाका भाग्य येवका म्हणून निमगून घेता. तशेंच नेक्स्ट 12 ऑगस्टाक परमा एकादशी उपास अनेक एकादशी येता. महिन्यात 2 येता. तशी ह्या जलकुड्यांनी 15 दिसा अनेक येता. सो तुम्ही तुमकां खंयची चॅप्टर जेवका की खंयची श्लोका जेवका की सो तुम्ही नाव देवी येता माया माताजी का भारती माताजी का पुरा. सो मस्त धन्यवाद. 7 अध्यायाने पुराजन भारी चंद कोण पठण केलें. भगवत पुराण कोंकणी तर्फे मस्त धन्यवाद देता. हरे कृष्णा. ओवर टू यू माया माताजी. हरे कृष्णा. हरे कृष्णा विद्या माताजी. भारी चंद कोण अँकरिंग केले. सगळ्यांनी भारी चंद कोण रिसाइट केलेले सर. आता आम्ही मुखार वचा 8 अध्याय आणि 9 अध्याय अक्षर परब्रह्म योग आणि राजविद्या राजगुण योग म्हणच्या दिवसाची रश्मी भट माताजी ಅಂತ टीम. ओवर टू यू माताजी. हरे कृष्णा. हरे कृष्णा. रश्मी भट माताजी जॉइन जावचे जायनी तांगे बदला काव अंटा. चॅप्टर 8 सांगचा येता आसाची रमा भट माताजी 1 to 4, शांता भट माताजी 5 to 8, मनोज कामत 9 to 12, शुभाबाई माताजी 13 to 16, दिव्या शणे माताजी 17 to 19, हांव सांगता 20 to 22, शैलाबाई माताजी 23 to 25, रश्मी भट माताजी 26 to 28. रमा भट माताजी तुम्ही स्टार्ट कर येता. ओम श्री परमात्मने नमः. अष्टमोऽध्यायः अक्षर ब्रह्मयोग. अर्जुन उवाच किं तद्ब्रह्म किम् आध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञ कथं को अत्र देस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः. अक्षरं ब्रह्म परमं श्री भगवान उवाच. अक्षरं ब्रह्म परमं स्वभावो आध्यात्मम् उच्यते. भूतभावात् भवकरो विसर्ग कर्म सन्नित अधिभूतं क्षरो भाव पुरुषादिदैवतम् अधियज्ञम् अमेवात्र देहमृतावरम्. हरे कृष्णा. अंतकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति स मद्भावं याति नास्तत्र संशयः. यं यं वापि स्मरन् भावं त्यजन्तं ते कलेवरं तं तमेवति कौन्तेय सदा तद्भाव भावितः. तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च मय्यप्रीतर्मनोर्बुद्धिर् मां वेश्यस्य संशयः. अभ्यासयोगेन युक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन्. हरे कृष्णा. मनोज कामत असावा. शांता भट माताजी तुम्ही कंटिन्यू करता वा 9 to 12. ओके. कैसे कविं पुराणम् अनुशासितारम् अणोरणीयाम् अस्मरुन् सरेद्य सर्वस्य दातारम् अचिन्त्य रूपम् आदित्यवर्णं तमसः पुरस्तात्. प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रूहोर्मध्ये प्राणमावेश सम्यक्
ततं परं पुरुषमुपैति दिव्यम् यदक्षरं वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागा यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोरथी निरुद्य च मूर्ध्युदायात् मनः प्राणम् अस्थितो योगधारणाम्। हरे कृष्णा। शुभापय माताजी। तानी नाती मोंदिस्ता कंटिन्यू करता। ओमित्येकाक्षरं ब्रह्म व्याहरन् मानुस्मरन् य प्रयाति त्यजन् देहं य स याति परमां गतिम् अनन्यचेताः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयम् अशाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्मभुवनालोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते। हरे कृष्ण। दिव्याशणे माताजी तुम्ही असा आहात। त्यांनी नामोंदिस्ता कंटिन्यू करता। सहस्रयुग पर्यन्तम् अहर्यत् ब्रह्मणो विदुः रात्रिं युग सहस्रान्तां तेहो रात्रविदो जनाः अव्यक्ताद्व्यक्तयः सर्वा प्रभवन्त्याहरागमे रात्र्यागमे प्रलीयन्ते तत्रैर्वा व्यक्तसंज्ञके भूतग्रामस एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ प्रभवत्याहरागमे परस्तस्मात् भावोऽन्यो अव्यक्तो व्यक्ता सनातनः यः स सर्वेषु भूतेषु नश्यस्तु न विनश्यति अव्यक्तोऽक्षर इत्युक्तं तमाहुः परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषस्य परः पार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्तानि भूतानि येन सर्वमिदं ततम्। हरे कृष्ण। शैलापै माताजी। हरे कृष्ण। यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयातायान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्म ब्रह्मविदो जना धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनं तत्र चान्द्रमसं ज्योतिर्योगी प्राप्य निवर्तते। मुकाविल भी सांगता हा शुक्ल कृष्णे गती हेते जगत शाश्वते मते एकया यात नावृत्ति अन्यम एकया याति अनावृत्तिम् अन्यया आवर्तते पुनः नैते स्मृति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम्। हरे कृष्णा। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु
ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भगवत प्राप्ति योगो नाम अष्टमोऽध्याय। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा। हरे कृष्णा सगळ्यांक धन्यवाद माताजी, रमा भट माताजी, शांता भट माताजी आणि शैलाबाई माताजी। तुम्ही प्रति एकादशी येणू रिसाइट करता ती अशी मुखारी येवका निमगून घेता। मस्त मस्त धन्यवाद। आम्ही मुखारच्या चॅप्टर 9 सांगच्या येता ती हेमाबाई माताजी 1 to 5, दीपा कामत 6 to 10, भूमिका कामत 11 to 14, माया आचार्य 15 to 17, नंदिता कामत 18 to 20, उषा शानबाग माताजी 21 to 25, श्रेयस कामत 26 to 27, प्रतीक्षा भट्ट 28 to 29, सुषमा कामत माताजी 30 to 34। हेमाबाई माताजी तुम स्टार्ट करूया। हरे कृष्णा। ओम नमो भगवते वासुदेवाय। अथ नवमो अध्यायः राजविद्या राजगुह्य योग। श्री भगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्य अनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे अशुभात्। राजविद्या राजगुह्यं पवित्रम् इदमुत्तमम् प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तव्यं कर्तुम् अव्ययम्। अश्रद्धाना पुरुषा धर्मस्य अस्य परं तप अप्राप्यमानि वर्तन्ते मृत्यु संसार वर्त्मनि। मया ततमिदं सर्वं जगत् व्यक्तमूर्तिना मत्सानि सर्वभूतानि न चाहं तेष्वस्थितः न च मस्तानि भूतानि पश्य मे योगमैश्वरम्। भूतभृन्न च भूतस्थो ममात्मा भूतभावनः। हरे कृष्णा। हरे कृष्ण। यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान्, तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय। सर्वभूतानि कौन्तेय प्रकृतिं याति मामिकां, कल्पक्षये पुनस्तानि कल्पाधौ विसृजाम्यहम्। प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः। भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात्, न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय। उदासीनवदासीनम् असक्तं तेषु कर्मसु, मय्यादक्षेण प्रकृतिः सूयते सचराचरम्। हेतुनानेन कौन्तेय जगद्विपरिवर्तते, अवजानन्ति मां मूढा मानुषीं तानुमाश्रितं। परं भावमजानन्तो मम भूतमहेश्वरम्। मोघाशमोघकर्माणो मोघज्ञानाविचेतसः, राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः। महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः, भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम्। सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः, नमस्यन्तश्च मां भक्त्या नित्ययुक्त उपासते। हरे कृष्ण। मायाचार्य असत्व तन्नात्मोन्दिस्ता सांगता। ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते, एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम्। अहं क्रतुरहं यज्ञः स्वदाहम् अहमौषधम्, मन्त्रोऽहम् अहमेवाज्यम् अहमग्निरहं हुतम्। पिताहमस्य जगतो माता धाता पितामहः, वेद्यं पवित्रमोङ्कार
रुक्सामायजुरेव च। हरे कृष्णा। नंदिता कामत माताजी। असावे तुम्ही नंदिता कामत माताजी। उषा शानभाग माताजी तुम्ही सांगता वा 18 तुकडू अडना माताजी। जय थँक हरे कृष्णा। गतिव्रता प्रभु साक्षी निवास शरणं सुहृत् प्रभवा प्रलयं स्थानं निधानं बीजं व्ययं तपामर्हतम् अहं वर्षं गृह्णामि मुत्सजामि च अमृतं चैव मृत्युश्च सदस्याहम् अर्जुन त्रैविद्यमां सोमपापूत पापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यम् असाद्य सुरेन्द्रलोकम् अश्नति दिव्यान् दिवि देवभोगान् ते त्वं भुक्त्वा स्वर्गलोकं विशालं क्षिणे पुण्ये मर्त्युलोकं विशन्ति एवं त्रयी धर्मम् अनुप्रपन्ना गतागतं कामकामे लभन्ते अनन्या चिन्तयन्तो माम् ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् एप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्या विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामे अभिजानन्ति तत्त्वेनातश्च वन्ति ते यान्ति देवव्रता देवान् पितॄन्यान्ति पितृव्रताः भूतानि यान्ति भूतेज्या यान्ति मद्याजिनोऽपि माम् पत्रम्। हरे कृष्णा। हरे कृष्णा। पत्रं पुष्पं फलं तोयं पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्तिप्रहतमश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जुहोषि ददासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम्। हरे कृष्ण। हरे कृष्णा। शुभाशुभ फलैरेवं मोक्षस्य कर्म बन्धनै संन्यास योग युक्तात्मा विमुक्तो मामुपैष्यसि समोहं सर्वभूतेषु न मे द्वेषोऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम्। हरे कृष्णा। हरे कृष्ण। अपि चेत्सु दुराचारो भजते मामनन्यभाक् साधुरेव समन्तव्यः समग्र्यावसितो हि सः क्षिप्रं भवति धर्मात्मा शश्वशान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थ व्यपाश्रित्य येऽपि स्युः पापयोनयः स्त्रियो वैश्यास्तथा शूद्रा तेऽपि यान्ति परां गतिम् किं पुनर्ब्राह्मणा पुण्या भक्ता राजर्षयस्तथा अनित्यामसुखं लोकमिमं प्राप्य भजस्व माम् मन्मना भव मद्भक्तो मत्याजी मां नमस्कुरु मामे वैश्यसि युक्तैव मात्मानं मत्परायणः। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजविद्या राजगुह्य योगो नाम नवमोऽध्यायः। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्णा। चाप्टर 9 रिसैट केलेले सर्वांक धन्यवाद. केला पुरा लास्ट मिनिट चेंजेस आशिल्ले
हेमा पै माताजी, दीपा कामत, भूमिका कामत, उषा शानबाग माताजी, श्रेयस, प्रतीक्षा भट, सुषमा कामत माताजी सर्वांकाय अनंत अनंत धन्यवाद. भागवत पुराण कोंकणीक आमके अवकाश दिलेलक रश्मी भट माताजी तत्पेण आणि मिके तत्पेण अनंत अनंत धन्यवाद. हरे कृष्ण. हरे कृष्णा दिव्या काणी माताजी भारी चंद को तुमगे टीम सकड़ाने मळले लक्ष्मी भट माताजी हांका आमी मस्त मस्त धन्यवाद. केन्ना तांणी कोऑर्डिनेट करून तांगे टीम घेवन येताची 2 चॅप्टर घेवन तांगे टीम रिसाइड करता. मस्त मस्त धन्यवाद माताजी. हरे कृष्णा. आता थांचे अध्याय वचा आमी विभूती योग कोणच्या इतिहासाची माया मल्ल्या टीम. हरे कृष्ण माताजी. दशमोध्याय विभूती योग रजिस्ट्रेशन करून घेते असते 1 to 7 माताजी, 8 to 14 कमला वसंत माताजी, 15 to 21 स्वाति माताजी, 20 to 28 प्रभुजी, 29 to 35 दीपा माताजी, 35 to 40 सुमित्रा माताजी. हरे कृष्णा. ओम श्री परमात्मने नमः. ओम श्री परमात्मने नमः. अथ दशमोऽध्यायः विभूति योगः. श्री भगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय प्रक्ष्यामि हितकाम्यया. न मे विदुः सुरगणाः प्रभवं न महर्षयः. अहमादिर्हि देवानां महर्षीणां च सर्वशः. यो मामजमनादिं च वेत्ति लोकमहेश्वरम्. असम्मूढ समर्थ्येषु सर्वपापैः प्रमुच्यते. बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः. सुखं दुःखं भवो भावः भयं चाभयमेव च. अहिंसा समता तुष्टिः तपोदानं यशः. भवन्ति भावा भूतानां मत्त एव प्रतद्विदाः. महर्षय सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाताः. येषां लोक इमा प्रजाः. एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः. सोऽविकम्पेन योगेन युज्यते नात्र संशयः. हरे कृष्णा. हरे कृष्णा. अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मद्भावजन्ते मां बुधा भावसमन्विताः. मच्चित्ता मद्गता प्राणा बोधयन्त परस्परं कथयन्तश्च मां नित्यं तुष्टिं च रमन्ति च. तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते. तेषामेव पार्थ ज्ञानजं तमः नाशयामात्मभावस्थो ज्ञानदीपेन. अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवां पुरुषं शाश्वतं दिव्यमादिदेवमजं भुवम्. अहो स्वामृषया सर्वे
देवर्षि नारदास्तथा असितो देवलो वाशं स्वयं चैव ब्रवीषि मे सर्वमेतद् मन्ये यन्मां वदसि केशव नहि ते भगवन् व्यक्तिं विदुदेवा न दानवाः। हरे कृष्ण। हरे कृष्ण। स्वयमेवात्मनात्मानं वेत्थ तं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते वक्तुमर्हस्य शेषेण दिव्याह्यात्मविभूतयः याभिर्विभिर्लोकान् इमां स्तवं व्याप्य तिष्ठसि कथं विद्यामहं योगिन् त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्तोऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूय कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम्। श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्याः आत्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्तन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णुः ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि। हरे कृष्ण। हरे वेदानां समवेदोऽस्मि वेदोऽस्मि देवानमस्मि वासवः इन्द्रियाणामनश्चास्मि भूतानमस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षरक्षसां वसूनां पावकश्चास्मि मेरु शिखरिणामहम् पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागरः महर्षीणां रघुहरं गिरामस्मैकमक्षरम् यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थ सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रव समुश्वानां विद्धि मामृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः। हरे कृष्ण। हरे कृष्ण। अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणामर्यमा चास्मि यमसंयमतामहं प्रह्लादश्चास्मि दैत्यानां कालकलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवतामस्मि
रामशस्त्रव्रतामहम् झषाणामकरश्चास्मि स्तोत्रसामस्मि जाह्नवी सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्या विद्यानां वादप्रवतदतामहम् अक्षराणामकरोऽस्मि द्वन्द्वसामासिकस्य च अहमेवाक्षयः कालः दाताहं विश्वतो मुखः मृत्यु सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्ति श्रीवाक च नारीणाम् स्मृतिमेधा धृतिक्षमा बृहस्साम तथा साम्नां गायत्री छन्दसामहम् मासानां मार्गशीर्षोऽहम् ऋतूनां कुसुमाकरः। हरे कृष्ण। हरे कृष्ण। द्यूतं चलयतामस्मि तेजस्वेजस्विनामहम् जयोऽस्मि व्यवसयोऽस्मि सत्त्वं सत्त्ववतामहम् वृष्टिनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनापवप्यहं व्यासः कविनामुशना कविः दण्डोतमयतामस्मि नीतिरस्मि जिगीषताम् मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम् यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यत् स्यात् मया भूतं चराचरम् नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष दुदेशत प्रोक्तः विभूतिर्विस्तरो मया यद्यद्विभूतिमत्तत्त्वं श्रीमतुर्जितमेव वा तत्तेवागच्छत्वं मम तेजो च सम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टभायमिदं कृष्णम् एकांशेन स्थितो जगत्। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विभूतियोगो नाम दशमोऽध्यायः। हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे। हरे कृष्णा सर्वजणांना भारी चंदकोन डिसाइड केलेलं आसा अशीची सर्व एकादशीक येवन डिसाइड करका म्हणून हांव तुमगेले मागून घेता आणि आम्ही या टिमाक भगवत पुराण कोंकणीचे आमकां अवकाश दिलेलेक तांकां हे हांव धन्यवाद सांगता। हरे कृष्ण। हरे कृष्णा हरे बोल माताजी भारी लागून तुमगे टीमान रिसेट केलेलं आसा मस्त मस्त धन्यवाद माताजी तुम्ही केन्ना येताची आणि मुखार यशी येवका म्हणून हांव रिक्वेस्ट करता। हरे कृष्ण माताजी। आता मुखार आमी 11 अध्यायाच्या विश्वरूप दर्शन योग म्हणच्या इतिहासाची 1 to 7 आरती प्रभु आणि तांगे ध्रुव 1 to 7 ना आरती प्रभु 8 to 14 तांगे ध्रुव सांगता आसा 15 to 21 संध्या ईश्वर माताजी 22 to 28 सुपर्णा भट माताजी 29 to 35 अश्विनी शानबाग माताजी 36 to 42 डॉक्टर कामाक्षी माताजी 43 to 48 सौम्या पै माताजी 49 to 55 आदित्या पै आरती प्रभु माताजी। हरे कृष्णा।
हरे कृष्ण। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीताम् अथैकादशोऽध्यायः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसंहितं यत्त्वयोक्तौ अजस्तेन मोहोऽयं विगतो मम भवाप्ययौ हि भूतानां श्रुत्वो विस्तरशो मया तत्त्वकमलपत्राक्षं महात्म्यामपि चाव्ययम् एवमेतद्ध्यात्तत्वम् आत्मानं परमेश्वरं द्रष्टुमिच्छामि ते रूपम् ऐश्वर्यं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभोः योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोथसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्वानुसृध्रान् अश्विनौ मरुतस्तथा बहुन्यदृष्टपूर्वाणि पश्याश्चर्याणि भारतम् इहैकस्थं जगत्कृत्स्नं पश्याद्य सचराचरं मम देहे गुडाकेश यच्चान्यद्द्रष्टुमिच्छसि। हरे कृष्ण। न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम्। अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यथायुधम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयम् देवं ततो मुक्तिम्। सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः। तत्रैकस्थं जगत्कृत्स्नं रविभक्तामनेकधा अपश्यद्देव देवस्य शरीरे पाण्डवस्तदा ततस्ता विस्मयाविष्टो पृष्ठदो मा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत। हरे कृष्ण। हरे कृष्ण। अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्गान् ब्रह्माणमीशं कमलासनस्थं ऋषींश्च सर्वानुरगांश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपम् नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप किरीटिनं गदिनं चक्रिणं च तेजो राशिं सर्वतो दीप्तमन्तम् पश्यामि त्वां दुर्निरीक्ष्यं समन्तात् दीप्तानलार्कोद्युतिम् अप्रमेयम् त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निदानम् त्वमव्यय शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तम् अनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रम् पश्यामि त्वां द्वीप्तमुतात्मवक्त्रं
त्वं तेजसा विश्वमिदं तपन्तम् द्वावा पृथिव्यो इदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वा दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रवर्तितं महात्मान् अमीहि त्वां सुरसङ्गा विशन्ति केचिद् भीताः प्राञ्जलयो गृह्णन्ति स्वस्ति त्वक्त्वा महर्षि सिद्धसङ्गाः स्तुवन्ति त्वां स्तुतिभिः पुष्कराभिः। हरे कृष्णा। हरे कृष्णा। रुद्रादित्या वसवो ये च साध्या विश्वेश्विनौ मरुतश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्घा वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्र नेत्रं महाबाहो बहुबाहुरुपादं बहूदरं बहुदंष्ट्राकरालं दृष्ट्वा लोकाः प्रव्यथितास्तथाहं नभस्पृशन् दीप्तमनेकवर्णौ व्याताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि शमं च विष्णो दंष्ट्राकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्म प्रसीद देवेश जगन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्रास् सर्वे सहैवावनिपालसङ्घैः भीष्मो द्रोणसूतपुत्रस्तथासौ सहास्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमाणा विशन्ति दंष्ट्राकरालानि भयानकानि केचिद्विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनां बहुवोऽम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामी नरलोकवीरा विशन्ति वक्त्राण्यभिविज्वलन्ति। हरे कृष्ण। हरे कृष्ण। यथा प्रदीप्तं ज्वलनं पतंगा विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोका स्तवापि वक्त्राणि समृद्धवेगाः लेलिह्यसे ग्रसमानः समन्ता लोकान् समग्रान् वदनेर्ज्वलद्भिः तेजोभिरापूर्य जगत्समग्रं भासस्तवोग्राः प्रतपन्ति विष्णुः आख्याहि मे को भवानुग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम्। श्री भगवान् उवाच कालोऽस्मि लोकक्षय कृत्वा वृद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थिताः प्रत्यनीकेषु योधाः तस्मात् त्वमुत्थिष्ठ यशो लभस्व जित्वा शत्रून् भुक्त्वा राज्यं समृद्धं मयैवैते निहता पूर्वमेव निमित्ता मात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया हतांस्त्वं जहिमा व्यतिष्ठा युद्धस्व जेतासि रणे सपत्तान्। संजय उवाच एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी
नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीतभीतः प्रणम्य। हरे कृष्ण। हरे कृष्ण। अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः कस्माच्च तेन न मेरन्महात्मन् गरीयसे ब्रह्मणो अप्यादिकर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेव पुरुषः पुराणस्त्वमस्य विश्वस्य परं निधानम् वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूप वायुर्यमो अग्निर्वरुण शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्ते अस्तु सहस्रकृत्वः पुनश्च भूयो अपि नमो नमस्ते नमः पुरस्तात् अथ पृष्ठतस्ते नमो अस्तु ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततो असि सर्वः सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्चावहासार्थमसत्क्रतोऽसि विहारशय्यासनभोजनेषु एको अथवाप्यच्युत तत्समक्षं तत्क्षामये त्वामहमप्रमेयम्। हरे कृष्ण। हरे कृष्ण। पीतासि लोकस्य चराचरस्य त्वमस्य पूजस्य गुरुचर्या न त्वस्तमस्त्यव्यगितकुतुज्ञो लोकत्रयेभ्यः प्रदीमा प्रभाव तस्मात् प्रणम्य प्रणिधाय कायां प्रसादये त्वामहमीशमीड्यम् पीतेव पुत्रस्य सखेव सख्यं प्रिया प्रियार्हसि देव सोढुम् अदृष्टपूर्वं रसितोऽस्मि दृष्ट्वां भयेन च प्रवर्धितं मनो मे तदेव मे दर्शय देवरूपम् प्रसीद देवेश जगन्निवास किरीटिनं कदिनं चक्रहस्तम् इच्छामि त्वं द्रष्टुमहं तदेव तनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते। श्रीभगवानुवाच मया प्रसन्नेन तवर्जुनेन्दं रूपं परं दर्शितामात्मा योगात् तेजोमयं विश्वमानन्तमाद्यं यन्मे त्वदधेन न दृष्टपूर्वम् न वेदयज्ञाग्रयर्णे न धान्ये न च क्रियाभिर्न तपोभिरुग्रे एवं रूप शक्यहं प्रलोके दृष्ट्वां त्वदीनेन कुरु प्रवीरा। हरे कृष्ण। हरे कृष्ण। मा ते व्यथा मा च विमूढभावो रूपं जपेतभिः प्रीतमाना पुनस्तं देवमे त्वमिदं प्रपश्य। संजय उवाच इत्यर्जुनं वासुदेवस्ततोक्त्वा
स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्यवपुः अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्ता सचेतास् प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदे नर्तपासा दानेन चेज्जया शक्या एवं विदो द्रष्टुं दृष्टवानसि मां भक्त्या त्वानन्यया शक्या अहमेवं विदुर्जनः ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म मत्परमो मद्भक्तासङ्गवर्जितः निर्वैरसर्वभूतेषु समावेति पाण्डव ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः। हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण. हरे कृष्णा. सगळ्यांनी भारी चंदकोन मिळालं असं. आरती प्रभू तुम्ही दुवे नाव कसं द्यावा? हरे कृष्णा. प्रतीक्षा प्रभु. संध्या ईश्वर माता. प्रतीक्षा प्रभु. प्रतीक्षा प्रभु. प्रतीक्षा प्रभु. भारी चंदकोन मिळले द्यावा. केदना शावसूल अम्मा लोटेयोनो मोणका मस्त मस्त धन्यवाद. संध्या ईश्वर माताजी, सुपर्णा भट माताजी, अश्विनी शानबाग माताजी, डॉक्टर कामाक्षी माताजी, सौम्याबाई माताजी आणि आदित्यबाई सगळ्यांनी भारी चंदकोन म्हणाल असं अशीच केदना येऊन तू मेरी साईड करतो म्हणून हांव रिक्वेस्ट करता. मस्त मस्त धन्यवाद सगळ्यांक. हरे कृष्ण. आता 12 अध्याय भक्ती योगा उत्कृष्ट पुढे आम्ही जपा टॉक ऐकू ना. सांगच्या ऐतिहासिक क्रिस विश्वंभर प्रभुजी मस्त तुमचं स्वागत आहे प्रभुजी. हरे कृष्ण. हरे कृष्ण. हरे कृष्ण. समस्त बांधवाक मेगेल साष्टांग नमस्कार आणि म्हाका आमंत्रण दिल्याक की जपा टॉक बद्दल हरिनामा बद्दल उलोवच्या खातीर जपा टॉक दिवच्या खातीर. तर मेगेल काय अशी क्वालिफिकेशन काही नाची एक हरे कृष्ण महामंत्रा बद्दल उलोवच्या खातीर. ते हांव कल बी आयकल्या प्रभुपादा कणी महाराजा कणी आणि कोणते शास्त्रास हे बी लेक्चर्स आयकल्या. हांव ते रिपीट करताच. मेगेल शुद्धीकरण खातीर तुमकां शुद्धीकरण खातीर. तर आम्ही पळयताचे हे हरे कृष्ण महामंत्र हे आमकां कलियुगात आमके एक मात्र उपाय आसा. हे कलियुगाचे कल्मश नाश करच्या खातीर की हरे कृष्ण महामंत्र आमी जप केल्यार तर पुरा कलियुगाचे कल्मश आमकां नाश जाता. काली कुकुर कदन यदि जाओ रे कलियुग पावन कली भयनाशन श्री सचिनंदन गाओ रे. तर कली काले नामरूप कृष्ण अवतार अशी म्हणल्यार की देव म्हणटा कृष्ण म्हणटा की हांव कलियुगात नावल रूपान अवतार जाला म्हणून. हरे कृष्ण महामंत्र आमके जप करताचे तर साष्टांग कृष्ण आमगेले जीवावर नृत्य करताचे डान्स करताचे. तर आमगे समक्ष उरताचे केन्ना आमी जप करताचे. तसं जाल्यार की कृष्ण ते महामंत्र भितर प्रस्तुत आसा. ताचे खातीर आमी अशें म्हणटा की आमी केन्ना जप करताचे कृष्ण आमकां समक्ष उरताचे. आमी केन्ना ध्यानपूर्वक लक्ष दिवन जप करताचे पूर्ण तल्लीन जावन आमी जप करताचे महामंत्रावर पूर्ण फोकस करून जप करताचे तेन्ना खंडीत एक्चुअली कृष्ण आमगेल समक्ष उरताचे. ते आमकां साक्षात जाता हळूहळू. कृष्ण मनात तशी तयार जाता आमी आमकां बरें करून आमी नांव जप करताचे.
तर अशी म्हणतात की आम्ही आम्ही देवाल मुखार आम्ही दर्शन करच्या वताचे राधा गोपीनाथ नायक देवाल मुखार दर्शन करच्या वताचे आमकने जशी आता सुमार लोक ने दर्शन करच्या वताचे देवाल दर्शन घेताचे पण तांकां काही ज्ञान नाची हे देव कोण देवाल बद्दल ज्ञान नाची फक्त देवाल रूप पळयतात तांणी तांकां आनंद जाता पण ज्ञान उरना ना म्हणून तांकां पुरा साक्षात्कार मेळना तांकां तर आम्ही जपा बद्दल आयकता हरिनाम महिमा आयकताच आम्ही तेन्ना आमी ने जप करताच ताजे फायदो वेगळे स्तरार उरता आणि ते जप करून आमी ते म्हणतात न्ही की हरिनामाच्या माध्यमातून आमगे दर्शन करताच आम जास्ती साक्षात्कार जाता आमकां तर आमी फक्त देवाल दर्शन घेवन आम पुरो साक्षात्कार जायना तशें म्हणटात की आमी हरिनामा भितर कृष्णा मेळना जाल्यार हरिनामा भितर कृष्णाक पळोवच्या जायना जाल्यार आमी खंयी पळोवचे जायना म्हणून तर हरिनामाच्या माध्यमांतूच आम कृष्णाक दर्शन घेवचें जाता आमकां तर आमी सुमार आमी उदाहरण पळयताच शास्त्रा भितर दुर्योधन जेसी आसा सुमार राक्षस आशिल्ले पुरा राक्षस प्रवृत्तीचे लोक आशिल्ले शास्त्रा भितर आमी कितले काणी पळयताचे रामायण महाभारता भितर दुर्योधन आसा ताणे कृष्णाक सुमार तागेले मुखार येद्राकाची पळयली उरता पण ताकने साक्षात बिलकुल तक रियलाइज जायना की हे कृष्ण म्हणून हे पूर्ण पुरुषोत्तम भगवान देव म्हणून तागेले सरेंडर जावका तागेले आत्मसमर्पण जावका म्हणून कसं ताका ज्ञान नाशिल्ले ही वॉज नॉट कृष्णा कॉन्शियस कृष्ण भावना भावित नाशिल मग तरी ते सरेंडर जाय नाशिल तो पूर्ण तरीकेन आत्मसमर्पण जाल ना ताणे ताजे विपरीत एक्चुअली ताका मारच्या उठील तो कळ्ळें तशी नेम पळयताचे रावण शिशुपाल हिरण्यकशिपू हिरण्याक्ष तांणी अशी ह्या फुट सुमार आमी राक्षस प्रवृत्तीचे लोक पळयताचे तांणी सुमार तांगेले मुखार देव पळयता आशिल्ले पण तांगेले ते देवाल दर्शन देवाल प्रार्थना आनी देवाल तांगेले पूजा करचे बदला तांकां मारच्या उठील तांणी तसं प्रवृत्तीचे लोक आशिल्ले तर ताजेन आमकां शिक्षण मेळटा की फक्त देव एक्चुअली दर्शन करना जशें म्हणटात न्ही आमगेले मुखार एक देव साक्षात येवन राबल्यार बी इफ यू आर नॉट कृष्णा कॉन्शियस आमी ने स्वता कृष्ण भावना भावित ना जाल्यार आमी ने देवाक ओळखचे बी जावचे ना आमकां कळ्ळें तर थ्रू कृष्णास होली नेम देवाल हरिनामात माध्यमातून आमगे देवाल दर्शन करचे जाता हे आम साक्षात जाता अशें आयकून आमकां तर कृष्ण भावनाची प्रोसेस आमी फॉलो करताचे आमी सुमार कार्य आमी करताचे सुमार सेवा करताचे आमी श्रवण करताचे आनी आयकताचे आनी वाचताचे आमी भक्ताल संग घेताचे सेवा करताचे आमी कितले कार्य आमी करताचे कृष्ण भावना भितर फेस्टिवल सेलिब्रेट करताचे हे वट्टू एक्टिविटीज आसात फक्त 1% उरता अशी म्हणटाचे कसं बाकी 99% आमगेले प्रगती कृष्ण भावना भितर कशी आता मात्र आमगेले जप कशी आम करतात न्ही आमगेले जपाचे क्वालिटी हरिनाम जपाचे बद्दल क्वालिटी आसा ताजेवर अवलंबून उरता आमगेली प्रगती बाकी सेवा ने आमी करतात न्ही ते पुरा फक्त मात्र 1% आसा आणि 99% 99% एक्चुअली ते मात्र आमगेले जपाचे क्वालिटी हरे कृष्ण महामंत्र जप करता जे क्वालिटी वयर अवलंबून आसता तर आमी जितली जप आमी ने बरेकन करताच्या तितली आमकां प्रगती बरेकन जाता कृष्ण भावना भितर तर हे एक ने सुमार आमी एक्टिविटीज करता जशें म्हणलें की रथ यात्रा करताचे फेस्टिवल सेलिब्रेट करताचे प्रोग्राम दवरताचे आमी आनी इतली आमी एक्टिविटीज सुमार नमून आमी एक्टिविटीज करता उरताच्यो हे वट्टू वस्तूने एक उद्देश आसा कसं लोकांक ने हरिनामा प्रती आकर्षित करच्या खातीर लोकांक ने हरिनामा प्रती लोकांनी हांगा आमंत्रण करच्या तुमी येवन आयकाया म्हणून आनी त्या उद्देश कसं लागता की तांकां हरिनामा प्रती आकर्षण करच्या खातीर तांणी हरिनाम जप करता म्हणून कळ्ळें तर हे एक ने चॅन्टिंग ऑफ द विलियम्स इज दी एसेन्स एक आमी दुकानात वचून आमी केन्ना की रोज एसेन्स घेवच्या वता गुलाबाचे एसेन्स घेवच्या वताचे ते इतली सान बाटली 100 200 300 रुपये उरता सान बट 10 ml बाटली उरता पण ताजे फाटल्यान विचार केला की ने हजारो गटल्यान रोज गुलाब उरताचे ताजे मेळ्ळे कितली सान बाटली एसेन्स तयार जाता ते पुरा तर सुमार नमून आमी एक्टिविटीज करताचे सगळ्यात उद्देश आसा हरे कृष्ण संस्था भितर फक्त मात्र लोकांक हे हरिनामा प्रती आकर्षण करच्या खातीर
तर हे हरिनाम जे असा एक मधुर मधुर असा एकदम इतली म्हणतात की मधुरम मधुरेभ्योपी मंगलेभ्योपी मंगलम पावनम पावनेभ्योपी हरे नाम एव केवलम. तर हरिनाम असा इतली मधुर असा की इतली मधुरताने आमकने आस्वादन करचक शिकका आमका. आणि ते एक प्रोसेस उरता जशे म्हणतात की एक कोणाक जॉन्डिस जाल ते व्यक्तीक तकने उसाचे रस शुगर केन ज्यूस असा ते पिवच्या गेल्यार तकने स्वीट दिसना ताका. पण ते हळूहळू ताणी पितीर गेल्यार तांकां ते स्वीटनेस ताका अनुभव जाता. तशीच हरिनाम इतली मधुर असा त्या मधुरताने पूर्ण जगा भितर जितली बी मधुरता आमकां दिसता वस्तू भितर ताजे बरोबर तुलना केन्ना करचे ना आमकां. तर खंयची बी भक्त असा ताका हरिनाम भितर तो मधुरता ताका आस्वादन जाता असा जगाची खंयची बी वस्तून ताजे तुलना तकने करता मीन्स ही विल बी एवर ब्लिसफुल. that person will ever blissful in his life. He will be means खरे आस्वादन खरे एक्चुअली खुशी खरे आनंद तोने तका अनुभव जाता हे हरिनाम जप करना मधुरता आस म्हणून. तशी आम्ही विचार करतात की आम्ही स्वतः प्रगती आम्ही एक टेस्ट करचे आता की आम्ही कशीने प्रगती करताच की ना म्हणून आम्ही भक्ती भितर हरिनाम जप आकर्षण जाताच की ना म्हणून कशी करचे टेस्ट की आमगेले भौतिक इच्छा असा ते आम कमी जाताच की ना म्हणून आणि आध्यात्मिक इच्छा आमगेले वाढताच की ना म्हणून हरिनाम प्रती आमकां आकर्षण वाढल्यार आणि ताजे बरोबर भौतिक इच्छा आमगेले कमी जाल्यार ते आमकां कळटा की ना आमगेले प्रगती जाताच म्हणून. कळ्ळें ते केन्ना दोन्ही वस्तू एक कडेन जायना. आमगेली भौतिक इच्छाय वाढता आणि हरिनाम प्रती बी रुची वाढता तशी केन्ना जायना ते. तर भौतिकने हे आमकां एक रोग आसा रोग ते भौतिक इच्छा जास्ती वाढते आमगेले ते एक रोग म्हण कितें ते हे आमकां हे जगा भितर दवरच्या खातीर तशी रोग आमकां वाडती उरता. ते रोग वाडू नये म्हणून आमगेले ते जपा बद्दल हरे कृष्ण महामंत्र बद्दल प्रती आमगेले आकर्षण वाडती उरका आमी. त्याची एक प्रोसेस आसा आमगेली कृष्ण भावना भितर प्रगती जावच्या खातीर. तर आमगे हृदयाचे शुद्धता केन्ना जातले केन्ना आमी ध्यान तो लक्ष दिवन आमी जप करतात न्ही तेन्ना आमी आमगेले हृदयाचे शुद्धीकरण जाता. आणि जप कशी करता आमी जप कशी करता एक पूर्ण तरीकेन आमी देवाल नांवाला आमी पूर्ण शरणागत जावका आमी. जशें आतां कळ्ळें आमकां त्रास जाल्यार आमी एक अशी दिसता फियर उरता आमकां भंय उरता तेन्ना एक सांज चालू उरता ते आम्माल वचून कळ्ळें की एक शेल्टर घेता आणि तांगेले शरण वता ताका सुखाचो अनुभव जाता. तशी म्हळ्यार आमकां ह्या जगा भितर एक भक्त आसा ताका अशी एक भंय उरता की कसं जातलो म्हणून. पण ते कृष्णाला एक्चुअली शरण घेतात न्ही भंय पुरा हरून वता तांतूला. तर ते हरे कृष्ण महामंत्र आमी शरण घेताच आमगेले भंय पुरा हरून वता. तशी त्या मुळात आमी जप केल्या मात्र एक्चुअली आमकां पूर्ण तरीकेन आमकां शरणागत आमकां फील जाता अशी आमकां अनुभव जाता. आणि लास्ट एक दोन पॉइंट आसा कडे हांव एंड करता. आणि एक म्हणतात की आमी जप कशी करता आमी एक अशी जशी आता एक घरात एक पोपट दवरता ते पोपट आमी कसं उलयतात ते रिपीट करते पुरा ते रिपीट कर आमी हरे कृष्ण म्हणटा पण तागेले गळ धरल्यार तो हरे कृष्ण म्हणना तो अशी काव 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 अशी म्हणटा कळ्ळें तशें आमगेलें जावचें ना. तर आमगेले पूर्ण म्हळ्यार कॉन्शियसनेस आमी कसं करता ते आमकां पूर्ण लक्ष उरता की आमी जप करता पूर्ण तरीकेन आमगे नियमित पूर्वक आनी लक्ष दिवन आमी जप केल्यार मात्र एक्चुअली आमकां ताजे फायदो मेळटा जप करचे म्हणून. तर ते केन्ना आमकां त्रास जाता केन्ना जिवना भितर त्रास केन्ना येवचेच जाय जगा भितर केन्ना बी कोणी म्हणचे ना की आमकां त्रास येवचे ना म्हणून. पण त्रास जाले तेन्ना आमी देवाल नांव आमी उडगास केलें ना जाल्यार आमी पुरा श्रम हे वय केवलम कळ्ळें. आमी हे पुरा स्कुलींग कॉलेजींग करता आसा कॉलेज आमी क्लासीस वता आसा एक्झामिनेशन आमी पास जाला जाल्यार ते कॉलेजा वचून फायदो बी नाची आमकां. तर ते हरे कृष्ण महामंत्र बी लक्ष दिवन जप करता नियमीत जप करताच आमी शरणागत जावन आमी जप करताच. आणि केन्ना ते परीक्षा येता की केन्ना त्रास येता जिवना भितर त्या टायम आमी हरे कृष्ण महामंत्र देवाल नांव उडगास केल्यार मात्र त्या टायम उपयोग जाता आमकां आनी त्या टायम मदत जाता. तसा टायमार आमी बरे टायमार आमी बरे करून जप केल्यार वायट टायमार आमकां देवाल नांव उडगास येता आमकां. ते एक टेस्ट आसा आमगेले. आणि लास्ट पॉइंट आसा की केन्ना बी
एक कशें आमकां दिसता जिवना भितर की आमगेलें चॅन्टिंग थोडें कमी जाता आसा, थोडे क्वॉलिटी बरें जायना आसा, मागीर थोडं डावन वता आसा म्हगेलें, नाजाल्यार आध्यात्मीक जिवना भितर म्हगेलें पुरो डावन जाता आसा, काही भावना समानाची म्हणून ना. तर कसं करचें त्या टायमार की एक श्रीमद भागवतां भितर अजामिला चॅप्टर आसा, अध्याय आसा, त्या वचून वाचचें. नाजाल्यार हरिदास ठाकूर एंड दी प्रोस्टिट्यूट, तांगेले ते चॅप्टर वाचल्यार न्ही चैतन्य चरितामृत भितर तेन्ना आमकां ना पूर्ण आमगेले टेस्ट आनी जपा प्रती रुचीने वापस येता आमकां, आनी आमी वापस त्याची स्वाद आमी जपा प्रती रुचीने आस्वादन करचें जाता आमकां. तशें केल्यार मात्र आमकां आमी मुखार वचचें जाता जप करना आनी कृष्णा भितर राहून एक्चुअली आमी वी कॅन बी व्हेरी हॅपी. सो वी कॅन ऑलवेज चॅन्ट अँड बी हॅपी. हरे कृष्णा. हरे कृष्णा प्रभुजी. मेलखांच्यान काही चूक जाल्यार म्हाका प्लीज माफ करा. म्हाका कितली ज्ञान आशिल्लें तितलें हांव तुमकां शेअर केलें. हरे कृष्णा प्रभुजी. हरे कृष्णा. हरिचंद्र कोण तुम्ही स्पष्ट रीतीने आमकां सांगितलं सर की हरिनामानाची देवाक प्राप्त करूं जाता. हरिनाम म्हणले एक आमकां आध्यात्मिक जिवनांत भारी लायक करता. तंतू हरिनाम करून मुखार सुका प्रगतीचे एक टेस्ट तुम्ही सांगितलं सर. हरिनामाचे आकर्षण वाढल्यार तशीच आनी भौतिक इच्छा उण जाल्यार आमी अध्यात्म जिवनांत मुखार वता असाची मला प्रगती टेस्ट तुम्ही आमकां दिलेले सर. टिप्प आमी अध्यात्म जिवनांत मुखार वचपाक. तशीच फक्त आमगेले क्वालिटी उणी जाल्यार अजा मिळाल काणी अशें पुरो वाचून आमी आमगेले क्वालिटी वाडोवका म्हण तुमी आमकां शिकयलें सर. प्रभुजी मस्त मस्त धन्यवाद. हरे कृष्ण. हरे कृष्ण. आता जपा टॉक जातरी आमी चॅन्टिंग करूया हरे कृष्ण महामंत्राचे. ते आमकां आमगेले डॉक्टर कामाक्षी माताजी हांगेर उठोवन चॅन्टिंग करूया. हरे कृष्ण माताजी. वेलकम टू यू. हरे कृष्ण माताजी. नमो विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामी नामिने नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद. नामाचार्य श्री हरिदास ठाकुर की जय. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण कृष्ण कृष्णा हरे राम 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 हरे हरे. हरे कृष्ण कृष्णा कृष्णा हरे राम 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 हरे हरे. हरे कृष्ण कृष्णा कृष्णा हरे राम राम हरे हरे. हरे कृष्ण कृष्णा कृष्णा हरे राम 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 हरे हरे. हरे कृष्ण कृष्णा हरे राम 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 हरे हरे. हरे कृष्ण कृष्णा हरे राम राम हरे हरे. हरे कृष्ण कृष्णा हरे राम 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 हरे हरे. हरे कृष्ण कृष्णा हरे राम राम हरे हरे. हरे कृष्ण कृष्णा हरे राम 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 हरे हरे. हरे कृष्ण कृष्णा हरे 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 राम राम हरे हरे.
हरे कृष्ण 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 हरे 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 राम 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 हरे हरे कृष्ण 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 हरे राम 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 हरे हरे कृष्ण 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 हरे राम राम हरे कृष्ण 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 हरे राम राम हरे कृष्ण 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 हरे राम राम हरे कृष्ण कृष्ण हरे राम राम हरे कृष्ण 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 हरे राम राम हरे हरे कृष्ण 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 हरे राम राम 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 हरे कृष्ण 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 हरे राम हरे कृष्ण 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 हरे राम राम हरे कृष्ण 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 हरे राम हरे कृष्ण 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 हरे राम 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 राम राम हरे कृष्ण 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 हरे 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 राम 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 हरे कृष्ण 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 हरे राम हरे कृष्ण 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 हरे राम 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 हरे
हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृंद। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृंद। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृंद। नामाचार्य श्री हरिदास ठाकुर की जय, श्री हरिनाम प्रभु की जय। हरे कृष्णा। हरी बोल. हरे कृष्ण माताजी, तुम्ही भारी चंदपण आमका शिकून दिलं चॅन्टिंग. मस्त मस्त धन्यवाद माताजी. हरे कृष्ण. कामाक्षी माताजी मस्त सेवा करतात आमगे भागवत पुराण कोंकणींत. मस्त मस्त धन्यवाद माताजी. हरे कृष्ण. आमगे मस्त चॅन्टिंग ग्रुप्स आसाची, कोण ग्रुप जॉईन करनी तांनी जॉईन करूं जॉईन करन तेल्यान आज कोर आज होड एकादशी अधिक महिन्यांतली पुरुषोत्तम मासाची, तो कोण जॉईन करनी तांनी जॉईन करूं. आता आम्ही 12th चॅप्टर आणि 13 चॅप्टर आमगे म्हणच्या इतिहासाची राजेश्वरी राव माताजी. ओव्हर टू यू माताजी. हरे कृष्ण. हरे कृष्ण. हरे कृष्णा. भागवत पुराण कोंकणी तर्फे आयोजन करची एकादशी आमका आज 12 अध्याय आणि 13 अध्याय सांगूक अवकाश दिला. आम्ही कासरगोडा सुकून सांगता असाची मालतिका माताजी आणि 1 तुकून 4 सिद्धी शानभोग 5 तुकून 8 वापस मालतिका मत सांगता असांची 9 to 12 मागीर ज्योतिषणे माताजी 13 to 16 आणि भारती भक्ता माताजी 17 to 20. 12 अध्याय मला ते स्टार्ट करायचे. हरे कृष्ण माताजी. ऐक पण तुम्ही सांगेल. हरे कृष्णा. मला तर काय ऐका ना. ना ऐका ना मग.
का एक पण लॉग लेफ्ट जाऊन एक पण जॉईन द्या. सेकंड हे सांगा. आता फर्स्टाचे सांगता 9 to 12 सांगा. अथ ओम श्री परमात्मने नमः. अथ द्वादशोऽध्यायः भक्ति योगः. अर्जुन उवाच. ऐकत वा? यस ऐकत. एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः. श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमा मताः. ये त्वक्षरमनिर्देशम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थम् अचलं ध्रुवम् सन्नियमेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः. हरे कृष्णा. देशोऽधिकतरस्तेषाम् अव्यक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्प्राप्यते. ये तु सर्वाणि कर्माणि मयि सन्न्यास्य मत्पराः अनन्येन योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पाता मय्यावेशितचेतसाम्. मय्येव मन आधस्व मयि बुद्धिं निवेशयः निवसिष्यसि मय्येव उत ऊर्ध्वं न संशयः. हरे कृष्ण. अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामि जातं धनञ्जय. अभ्यासेभ्य समर्थोऽसि मत्कर्म परमो भव. मदर्थम् अपि कर्माणि कुर्वन् सिद्धिम् अवाप्स्यसि. हरे कृष्ण. अथैतदप्यशक्तोऽसि कर्तुमद्योगमाश्रितः सर्वकर्मफलं फलत्यागं ततः कुरु यतात्मवान्. श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागः त्यागशान्तिरनन्तरम्. हरे कृष्ण. अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखः सुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यार्पितमनोर्बुद्धिः यो मद्भक्तः स मे प्रियः. यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगै मुक्तो यः स च मे प्रियः. अनपेक्ष शुचिर्दक्षः उदासीनो गतव्यतः सर्वारंभ परित्यागी यो मद्भक्तः स मे प्रियः. हरे कृष्णा. न हृष्यति न द्वेष्टि न शोचति न कांक्षति शुभाशुभ परित्यागी
भक्तिमान्यास मे प्रियः समशत्रौ च मित्रे च तथा मानोपमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतः स्थिरमतिर्भक्तिमान् मे प्रियो नरः हेतुधर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धदानमत्परमा भक्तास्तेतीव मे प्रियाः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे द्वादशोऽध्याय भक्तियोगो नाम श्रीकृष्णार्पणमस्तु। हरे कृष्ण। आता 13 अध्याय सांगू का 1 to 4 आवसंकास 5 to 8 राजश्री कामत माताजी 9 to 12 संध्या शणै माताजी 13 to 16 गीता अशोक शणै माताजी 17 to 20 अरुणा कामत माताजी 21 to 25 ज्योतिपई माताजी 26 to 30 गीता रामचंद्र शणै माताजी 31 to 34 प्रतिभा पै माताजी। ओम श्री परमात्मने नमः। अथ त्रयोदशोऽध्यायः क्षेत्र क्षेत्रज्ञ योगः। श्री भगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्र क्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम तत्क्षेत्रं यच्च यादृच्च यद्विकारि यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। हरे कृष्णा। महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचराः इच्छाद्वेषः सुखं दुःखं सङ्गातश्चेतनाधृतिः एतत् क्षेत्रं समासेन सविकारमुदाहृतम् अमानित्वमदम्बित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम्। हरे कृष्ण। तिरनभिष्वङ्ग पुत्रदारगृहादिषु नित्यं च समचित्तत्व मिष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्व मरतिर्जन संसदि अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्त मज्ञानं यदनोऽन्यथा ज्ञेयं यत्तत्
तत्र वक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सदुच्यते। हरे कृष्ण। सर्वतस्पाणिपादं तत् सर्वतोक्षिशिरोमुखम् सर्वतः श्रुतिमल्लोके सर्वम् आवृत्य तिष्ठति सर्वेन्द्रियगुणाभासम् सर्वेन्द्रियविवर्जितम् असक्तं सर्वभश्चैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तद्विज्ञेयं दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तम् इव च स्थितं भूतभर्तृ च तज्ज्ञेयं ग्रहिष्णु प्रभविष्णु च। हरे कृष्ण। ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विध्यनादीवुभावपि विकारांश्च गुणाश्चैव विद्धि प्रकृतिसम्भवान् कार्यकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते। हरे कृष्ण। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदसद्योजि जन्मसु य एवं वेति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये सांख्येन योगेन कर्म योगेन चापरे अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः। हरे कृष्ण। यावत् संजायते किंचित सत्वं स्थावरजंगमं क्षेत्रक्षेत्रज्ञ संयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्व विनश्यन्तं यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि नस्त्यात्मनात्मानं ततो याति परां गतिं प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति यदा भूतपृथग्भावम् एकस्तमनुपश्यति तत एव च विस्तारं ब्रह्म संपद्यते तदा। हरे कृष्ण। गीता का प्रतीक ना की तू कंटिन्यू कर। अनादित्वा निर्गुणत्वात्
गुणत्रयविभागयोगत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौक्ष्म्यात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयत्येकः कृत्स्नं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्र क्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूत प्रकृति मोक्षं च ये विदुर्यान्ति ते परम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे क्षेत्र क्षेत्रज्ञ विभागयोगो नाम त्रयोदशोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। ओम श्री कृष्णार्पणमस्तु। हरे कृष्ण। आज श्लोक मला सगळ्यांक धन्यवाद। आणि आमका हे श्लोक म्हणूक 2 अध्यायाचे इतले श्लोक सांगूक अवकाश दिलेक भागवत पुराण कोंकणीक वेदिकेक धन्यवाद सांगता संचे। हरे कृष्णा। ओवर टू यू माताजी। हरे कृष्णा राजेश्वरी माताजी, मस्त मस्त धन्यवाद। केदनाय तुम्ही तुमगे टीम घेऊन येताजी 2 चॅप्टर रिसाइड करताजी, मस्त धन्यवाद। अशी केदनाय योग का माताजी, मस्त मस्त। हरे कृष्ण। हरे कृष्ण। आता 14 अध्यायावरच्या आम्ही गुणत्रय विभाग योग कोणच्या इतिहासाची 1 to 7 प्रत्युषा किणी, 8 to 14 प्रिया किणी माताजी, 15 to 21 देविका कामत माताजी, 22 to 27 विशालाक्षी मल्ल्या माताजी। 4 to प्रतीक्षा। हरे कृष्ण। अथ चतुर्दशोऽध्यायः गुणत्रय विभागयोगः। श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः। इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च। मम योनिर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत। सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिः अहं बीजप्रदः पिता। सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम्। तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ। रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम्। तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिः तन्निबध्नाति भारत। हरे कृष्ण। हरे कृष्ण।
सत्वं सुखे संजयति रजः कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत रजस्तमश्चाभिभूयः सत्वं भवति भारत रजः सत्वं तमश्चैव तमः सत्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विवृद्धं सत्यमित्युत लोभः प्रवृत्तिरारम्भः कर्माणामशमस्पृहा रजसहितानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्सहितानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्वे प्रवृद्धे तु प्रलयं याति देहभृत तदोत्तमविदां लोकान् अमलान् प्रतिपद्यते। हरे कृष्ण। हरे कृष्ण। रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहुस् सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम् सत्त्वात् संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारै यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतानतीत्यत्रीन् देही देहसमुद्भवान् जन्म मृत्युजरा दुःखैर्विमुक्तो मृतमश्नुते। अर्जुन उवाच कैर्लिङ्गान् अतीतो भवति प्रभो किमाचारः कथै चैतांस् त्रीन् गुणान् अतिवर्तते। हरे कृष्ण। हरे कृष्णा। विशालाक्षी मल्ल्या माताजी असायचे तुम्ही। आचमन दिसता विद्या माताजी तुम्ही म्हणता कंटिन्यू करू बे पुणे नागतले। हरे कृष्णा। माताजी हांव सांगचवा। हाँ सांग सांग। खंय तुले न्हू 22 तो 22 to 27 एंड तम। श्री भगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनः गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यः तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्म भूयाय कल्पते
ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रय विभागयोगो नाम चतुर्दशोऽध्यायः। श्रीकृष्णार्पणमस्तु। हरे कृष्ण। हरे कृष्णा. मस्त मस्त धन्यवाद प्रदेशा दोन्ही तुम्ही स्लॉट म्हणले. मस्त धन्यवाद चंदा. अशी केदना येऊन तुम्ही म्हण का अशी चीट गेला प्रिया केणी हा काय मस्त मस्त धन्यवाद. केदना दोघे येऊन पार्टिसिपेट करताची अशी केदना येऊ का माताजी. हरे कृष्ण. श्री देवकी कामत हा काय मस्त मस्त धन्यवाद सांगता. हरे कृष्ण माताजी. अशी केदना येऊन म्हण का म्हणून विनंती करता. आता मी 15 अध्यायाच्या पुरुषोत्तम योग म्हणच्या इतिहासाची 1 to 7 आशा नायक माताजी, 8 to 14 वनिता पै माताजी, 15 to 20 गौरी भट माताजी. ओवर टू यू आशा नायक माताजी. हरे कृष्ण. हरे कृष्ण. ओम श्री परमात्मने नमः. अथ पंचदशोऽध्यायः पुरुषोत्तम योगः. श्री भगवान् उवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तमधश्चोर्ध्वं प्रसृतास्तस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसृता पुराणी निर्मानमोहाजितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञैः गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति. हरे कृष्ण. शरीरं यदवाप्नोति यच्चापुच्छामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्. श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते. उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः. यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्त्योऽप्यकृतात्मानो नैनं पश्यन्त चेतसः. यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नो तत्तेजो विद्धि मामकम्. कामाविश्य च भूतानि धारयाम्यहमोजसा उष्णामि च औषधी सर्वाः सोमो भूत्वा रसात्मकः. अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्. हरे कृष्णा. हरे कृष्ण.
सर्वस्वचाहं हृदि सन्निविष्टो मत्तः स्मृतिज्ञान अपोहनं च वेदेश सर्वैः अहमेव वेद्यो वेदान्तकृद्वेद विदेह चाहं द्वाविमो पुरुषौ लोके क्षरक्षाक्षर एव च क्षर सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तम पुरुषस्त्वन्य परमात्मेतु दाहतः यो लोकत्रयमाविश्य बिभ्रतव्ये ईश्वरः यक्ष्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमा अतोऽस्मि लोके वेदेश पतितः पुरुषोत्तमः यो मामेवमसम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघः एतद् बुद्ध्वा बुद्धिमान् सा कृतकृतश्च भारत ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तम योगो नाम पंचदशोऽध्यायः। श्रीकृष्णार्पणमस्तु। हरे कृष्ण। हरे कृष्णा, हरि बोल. सगळे माताजीनं, आशा नायक माताजी, अनिता पै माताजी आणि गौरी भट माताजी सगळ्यांनी भारीच नको म्हणेल असं केदनायोनो रिसेट करताची आज तांगेल एक भाग आहे की एच पुरुषोत्तम सांगतो तांका पुरुषोत्तम अध्याय रिसेट करून मेळ्ळ्या. मस्त मस्त भाग्यवान. धन्यवाद माताजी सगळ्यांक. केदनायशी तुम्ही रिसेट करून रिक्वेस्ट करता. आता 16 अध्यायावरची फुडें हांव थोडे अनाउन्समेंट करता. हाय सकाळी 6:30 गंट्याक जपा सेशन आसा हरे कृष्ण महामंत्राचे 16 माळ जपता ती कोणाक कितली करची आसली तितले तांणी करून तांणी लॉग आउट जावेत. केदनाय जॉईन करूं केदनाय तांणी लॉग आउट करूं. तशीच 6:30 गंट्याकची डॉक्टर विश्वरूप प्रभुजी हांगेले टॉक आसतले. भारी लायक करून तांणी उलयताची जप कसल्यार करता कशी करता मस्त करून आमकां टिप्स मेळटा. सगळ्यांनी जॉईन करता म्हणून हांव रिक्वेस्ट करता. तशीच 10 गंट्याक इंडियन टायम 8:30 UAE टायमाक पुरुषोत्तम मंथ स्पेशल सेशन ग्लोरियस जौराष्टकम वर्स 3 and 4 आसता. स्पीकर 5 आसाची हरग्रेस व्रजगोपी माताजी. आमी भारी लायक आसता. सगळ्यांनी जॉईन करता म्हणून हांव रिक्वेस्ट करता. तशीच मंडे वेडनेसडे आणि फ्रायडे भगवद्गीता सुबोधिनी क्लास चलता आसा. सगळ्यांक गोत्तू आसा. अनेक चड जणांना तुमकां गोत्त आशिल्ले जनाक सांगून तुम्ही सगळ्यांनी जॉईन करता म्हणून हांव रिक्वेस्ट करता. आता सोमार तकून 15 अध्याय चलता. भारी एक फूड एक आमगेल भाग की एच म्हयन्यान तुळची आमगेल 15 अध्याय येयला. सगळ्यांनी जॉईन करता. तशीच 12 ऑगस्टाक शेनवारा परम एकादशी नेक्स्ट एकादशी कोणाक श्लोक म्हणचे आसपी तांणी विद्या माताची भारती माताची म्हाका नाव दिल्यार आमी तुमगेलें नाव लिस्टांत घालताची. आता 16 अध्यायाक वचा एंकरिंग करूं येताची विद्या माताजी. ओवर टू यू माताजी. हरे कृष्ण. हरे कृष्ण अमायक. मस्त मस्त धन्यवाद. सो पुराय जनान भारी चंद कोन रिसाइट केलें 8 दाखून 16 तनक 15 तनक. सो आता मी 16 अध्याया वचा दैवासुर संपदा विभाग योग हे सांगू येतसची 1 to 8 शिशीर्षानुभाग 9 to 16 शरदीशानुभाग आणि 17 to 24 रश्मीशानुभाग. हरे कृष्णा. शिशीर तू स्टार्ट करूं देवा. हरे कृष्णा. श्री गुरुभ्यो नमः. अथ षोडशोऽध्यायः दैवासुर सम्पद्विभागयोगः.
श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दया भूतेष्वलो लुप्त्वम् मार्दवं ह्रीरचापलम् तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं च अभिजातस्य पार्थसम्पदमासुरीम् दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता माशु च सम्पदं दैवीम् अभिजातोऽसि पाण्डव द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जना न विदुरासुराः न शौचं नापि चाचारः न सत्यं तेषु विद्यते असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम्। हरे कृष्ण। हरे कृष्ण। एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्तुग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरन् दम्भमानमदान्विताः मोहात् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयां च प्रलयान्तामुपाश्रिताः कामोपभोगपरमाः एतावतिति निश्चिताः आशापाशशतैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुः अनिष्ये च परानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्षे दास्या विमोदिष्ये इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ताः मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविताः स्तब्धाः धनमानमदान्विताः यजन्ते नाम यज्ञैस्ते दम्भेन विधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः मामात्मपरदेहेषु
द्विषन्तोऽभ्यसूयकाः तानहं द्विषतः क्रूरान् संसारेषु नराधमान् क्षिपाम्यजस्रमशुभान् आसुरीष्वेव योनिषु आसुरीं योनिमापन्नाः मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्त्यधमां गतिं त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामः क्रोधस्तथा लोभः तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयः ततो याति परां गतिं यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिं तस्मात् शास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः। श्रीकृष्णार्पणमस्तु। हरे कृष्ण हरि बोल. आज आम्हाला हे श्लोकातून जणांका मनमंटुತ್ತಿಲ್ವಾ? ಶರದಿ 14 ಚಾಪ್ಟರ್ एकदम बाय हार्ट. हा मका यान मुगोगोंड अयो देवा मगलाची करता. हा भारी चंदकन सांगली गोंडा तुवे. नेक्स्ट नेक्स्ट श्लोक. ओके तुगे अनिकेत ना. अच्छा 17 to 24 नेक्स्ट एकादशीक शरदील श्लोक. बाय हार्टेत मुगोगोंडा तुका. तू 15 चॅप्टर वाचेत आरामेली. ओके देवा भारी चंदकन सांगला. तसे शिशीर कसं म्हण देवा कसं नाही ॲज युजल कसं नाही एव्हरग्रीन प्रतिपटी. हा ह्या पटी स्वामालेद्रा म्हणचे 12th अध्याय म्हणचे तुमका चान्स मेळ्ळा ना तुका प्रत्यक्षाक भारी चंदकन सांगला देवा. स्वामाला आशीर्वाद मेळ्ळो तुमका. खूप खूप मस्त मस्त धन्यवाद रश्मी तुमका तुका तुका दोग जण शिरडोय. हा नेक्स्ट स्वामालागे शरदीन वच्चे सांगचाक न्हू शरदी श्लोक सांगचाक. हा ओके मग ओके मस्त मस्त धन्यवाद. भगत पुराण कोंकणी तर्फे मस्त धन्यवाद दिता. हरे कृष्ण. सो आता मी 17 अध्यायाच्या 17 अध्याय सांगू येत सची 1 to 7 योगिता हेगडे माताजी, 18 to 14 शैला माताजी, 15 to 21 शोभना माताजी and 22 to 28 रामकृष्ण प्रभुजी. हरे कृष्ण. योगिता हेगडे माताजी तुम्ही शुरू करूयात. हरे कृष्ण. ओम श्री परमात्मने नमः. श्रीमद् भगवद गीता अथ 17 अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः. श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु. तत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत. श्रद्धामयोऽयं पुरुषो योच्छत्रस्य एव च. यजन्ते सात्विका देवान् यक्षरक्षांसि राजसा. प्रेता भूतान् गणाश्चान्ये यजन्ते तामसा जनाः. अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः. दम्भाहंकारसंयुक्ता कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः.
माय चैवान्तः शरीरस्थन् तान् विद्यासुरनिश्चयान् आहारस्तु सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु। आयु सत्त्वबलारोग्य शैलजा माताजी। हरे कृष्ण। ನಾಂಶ್ವತನ್ನಿ हरे कृष्ण। म्हणूवे हा हा योगिता माताजी तुम म्हणाच खंय पर्यंत म्हणका 8 to 14 8 to 14 वे राइट। आयुस्तत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृद्या आहारः सात्विकप्रियाः कट्वं ललवणात्युष्ण तीक्ष्णरूक्षविदाहिनः आहार राजसस्येष्टा दुःखशोकामयप्रदाः यातयामं गतरसं पूतिपर्यूषितं च यत् उत्तिष्ठमपि चामेध्यं भोजनं तामसप्रियम् अफलाकाङ्क्षिभिर्यज्ञो विधिदृष्टो य इज्यते यष्टव्यमेवेति मनसा समाधाय स सात्विकः अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् इज्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसम् विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणम् श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विजगुरुप्राज्ञ पूजनं शौचमार्जवम् ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् साध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते मतप्रसादसौम्यत्वं मौनात्मा विनिग्रह भावसंशुद्धिरित्येत तपो मानसमुच्यते श्रद्धया परया तप्तं तप्तास्त्रिविधं सनुत् अफलाकाङ्क्षिभिर्मुक्ते स्वातिकं परिचक्षते सत्कारामानपूजार्थं तपोदम्भेन चैव यत् क्रियते दह्या प्रोक्तं राजसं चलमध्रुवं मूढो अहमता यत् पीडाया क्रियते तपा पर्यशोचाधनार्थापं तत्तामसमुदहृतं दानाव्यामिति दानं दीयते तपकारिणे देशे कालेन च पैत्रे च तदानं सात्विकसंयतं यतु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तदानं राजसावृतम् आदेशकालेन यतना पात्रात्या च दीयते असत्कृत्वां वज्ञानं यथामासमुदाहृतम् ओम हरि ओम शोभना माताजी। हाँ ओके ओके हरे कृष्णा। ओम तत्सदिति निर्देशो ब्रह्मणस्त्रिविधः स्मृतां ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिता पुरां तस्मादोमित्युदाहृत्य यज्ञदानतपक्रियां प्रवर्तन्ते विधानोक्तां सततं ब्रह्मवादिनां तदित्यनभिसन्धाय फलं यज्ञतपः
क्रिया दानक्रियाश्च विविधा क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सशब्द पार्थ युज्यते यज्ञे तपसि दाने च स्थिति सदिति चोच्यते कर्मचैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो ह्यः। ओम तत्सदिति श्रीमद्भगवद्गीतासुपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रय विभाग योगो नाम सप्तदशोऽध्यायः। हरे कृष्णा कृष्ण कृष्णा हरे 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 रामा राम राम हरे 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 कृष्णा कृष्ण कृष्णा हरे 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 रामा राम राम हरे हरे। हरि ओम। हरे कृष्णा. रामकृष्ण प्रभूजी तुम्ही भारी चंदकून सांगलं अशी प्रति एकादशी येऊ कामना तुमगेला निमून घेता असं म्हणे आमगेला तुम्ही प्रभूजी मस्त उणे असोची सो तुम्ही तुमगेला कोणी आणि कोणी तुमगेला प्रभूजी असले सांगायची आज एक्चुअली हांव बेंगळूरसान आज ट्रॅव्हल केले बट लकीली ते कृष्णान म्हाका एक चान्स दिला की हांव 6 घंटे भितर घरा कडेन येवन पावलो आणि आमगेले सांग मस्कता 6 घंट्याचे आणि 7 घंट्या मागीर म्हाका म्हणजे आख्खा ऑलरेडी जॉईन जाल्ली उषा शानबाग तीन म्हणे ना 16 चलत असा स्टार्ट कर म्हणून. अच्छा ओके. अशी तुमका कृष्ण मौका दिता असं प्लीज तुम्ही त्या काण घेऊ नकाची प्रति एकादशी याची भगत पुराण कोंकणी तर्फे मस्त धन्यवाद. हरे कृष्ण. हरे कृष्ण. तशीची योगिता हेगडे माताजी मस्त मस्त धन्यवाद. अशी प्रति एकादशी याची योगिता हेगडे माताजी तुम्ही तशीची सेव करायची आमकां श्रवण करचे आमकां मौका दियाची सो प्रति एकादशी हो कमणा तुमगेला निमगून घेता मस्त मस्त धन्यवाद. हरे कृष्ण. तशी शोभना माताजी तुम्ही रेग्युलर आशिल्लींची स्टार्टिंग आता मधमध्येची केची शोभना माताजी मिस जाता असाची शोभना माताजी प्रति एकादशी हो कमणा तुमगेला निमगून घेता सो स्टार्टिंग तुम्ही प्रति रेग्युलर आशिल्लींची आता मध्येची के चुकलींची सो आनी मुखार रेग्युलर तुम्ही हो कमणा तुमगेला निमगून घेता सो पुराजनाक भगवत पुराण कोंकणी तर्फे मस्त मस्त धन्यवाद. हरे कृष्ण. सो आता मी 18 अध्याय वचके 18 अध्याय घेऊन येता सजी टीमा ज्योती नायक माताजी ने हांगेल टीमा. हरे कृष्ण ज्योती नायक माताजी. हरे कृष्ण. हरे कृष्णा. आदि 18 अध्याय वजूक आमगेल उट्टसची 1 to 7 शैला माताजी 8 to 14 अक्षता नायक माताजी 15 to 21 श्यामला भट्ट माताजी 22 to 28 अनुपमा नायक माताजी 29 दुकुन 35 हीरा माताजी 36 दुकुन 42 पार्थव नायक आणि 43 दुकुन 49 आर्णव नायक 50 दुकुन 56 हा म्हणतस 57 दुकुन 63 प्रज्ञा भट्ट माताजी 64 दुकुन 70 प्रेमापई माताजी मैं 71 दुकुन 78 रचना शर्मा माताजी. हरे कृष्णा. शैला माताजी तुम स्टार्ट कर. हरे कृष्णा. ओम श्री परमात्मने नमः. अथ 18 मोक्ष संन्यास योगः. अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम् त्यागस्य च ऋषिकेश पृथक् केशिनिषूदन. श्रीभगवानुवाच काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः. त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः
यज्ञदान तपः कर्म न त्याज्यमिति चापरे निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः यज्ञदान तपः कर्म न त्याज्यं कार्यमेव तत् यज्ञोदानं तपश्चैव पावनानि मनीषिणाम् एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम् नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्याग तामसः परिकीर्तितः। हरे कृष्णा। हरे कृष्णा। दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् स कृत्वा राजसं त्यागन्नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नियतं क्रियतेऽर्जुन सङ्गं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः न द्वेष्ट्य कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलम् भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित् पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता करणं च पृथक् विधम् विविधाश्च पृथक् चेष्टा दैवं चैवात्र पञ्चमम्। हरे कृष्णा। शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः तत्रैवं सति कर्तारमात्मानं केवलं तु यः पश्यत्यकृतबुद्धित्वान् न स पश्यति दुर्मतिः यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स इमान् लोकान् न हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसंख्याने यथावत् शृणुतान्यपि सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तौ विभक्तेषु तज्ज्ञानौ विद्धि सात्विकम् पृथक्त्वेन तु यज्ञानं नानाभावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानौ विद्धि राजसम्। हरे कृष्ण। यत्तु कृत्स्नवदे कस्मिन् कार्ये सत्यं हेतुकम् अतत्त्वार्थवदल्पं च तत्तामसमुदारतं नियतं सङ्गरहितम् अरागद्वेषतक्रतम् अपलप्रेप्सुना कर्म यत्तत्सात्विकमुच्यते यत्तु काम्येप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तत्राजसमुदारतम् बन्धं क्षयं हिंसाम् अनवेक्ष्य च पौरुषं मोहादारभ्यते कर्म यत्तत्तामसमुच्यते मुक्तसङ्गोहनः वा धृत्युत्साहः समन्वितः सिद्धसिद्ध्यो निर्विकारः कर्ता सात्विक उच्यते रागी कर्म फलप्रेषुः लुब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजस परिकीर्तितः अयुक्तः प्राकृतः स्तब्धः शठो नैक्षति कोलसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते। हरे कृष्ण। बुद्धिर्भेदं धृतेश्चैव गुणस्तस्त्रिविधं शृणु रोचमानमशेषेण पृथक्त्वेन धनञ्जय
प्रवृत्तिं च निवृत्तिं च कार्यकारे भयाभये बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी यया धर्ममधर्मं च कार्यं च कार्यमेव च अयथावत्र जानाति बुद्धिः सा पार्थ राजसी अधर्म धर्ममिति या मन्यते तमसावृता सर्वार्थान विपरीतांश बुद्धिः सा पार्थ तामसी धृता यया धारयते मनः प्राणेन्द्रिय क्रियः योगेनाव्यभिचारिण्या धृतिः सा पार्थ सात्विकी धृता धारयते प्रसंगेन फलाकांक्षी धृतिः सा पार्थ राजसी यया स्वप्न भयं शोकं विषादं मदमेव च न विमुञ्चति धर्मेधा धृतिः सा पार्थ तामसी। हरे कृष्ण। हरे कृष्ण। सुखं द्विधान्यं त्रिविधं शृणुमेव भरतर्षभ अभ्यासाद्रमते यत्र दुःखान्तं च निगच्छति यत्तदग्रे विषमिव परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजम् विषयेन्द्रिय संयोगात् यतदग्रे मृतोपमं परिणामे विषमिव तत्सुखं राजसंस्कृतम् यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोतं तत्तामसमुदायितं न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्वं प्रकृतिर्जैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः ब्राह्मणक्षत्रिय विशां शूद्राणां चापरग्धपा कर्माणि प्रविभक्तानि स्वभाव प्रभवैर्गुणैः शमो दमस्तपः शौचं शान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्मा स्वभावजम् शौर्यं तेजोधृतिदाक्षं युद्धे चाप्यपलायनं दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजम् कृषि गौरक्ष वाणिज्यं वैश्यकर्म स्वभावजम् परिचर्यात्मकं कर्म शूद्रस्यास्पि स्वभावजम् स्वे स्वे कर्मण्यभिरितः संसिद्धिं लभते नरः स्वकर्म निरतः सिद्धिं यथा विन्दति तच्छृणु यथा प्रवृत्तिर्भूतानां येन सर्वविदुं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वनर्मो विगुणः परधर्मा तस्वनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेयं सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृताः असुप्तबुद्धि अरुंधती कसं झालंय? झाली बाप्पा झालं ओके. हरे कृष्णा. सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तो धृत्यात्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषौ व्युदस्य च
विविक्त सेवी लग्वाशी यत वाक्काय मानसः ध्यान योग परो नित्यं वैराग्यं समुपाश्रितः अहंकारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तो ब्रह्म भूयाय कल्पते ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते पराम् भक्त्या मामभिजानाति यावान् यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरम् सर्वकर्माण्यपि सदा कुर्वाणो मद्वपाश्रयः मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययम्। हरे कृष्णा। हरे कृष्णा। चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्पर बुद्धियोगं पश्चित्य मच्चित्त सततं भव मच्चित्त सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अथ चेत त्वम् अहङ्कारं न श्रोष्यसि विनश्यसि यदहङ्कारमाश्रित्य न योत्स्य इति मन्यसे मिथ्यैष व्यवसायस्ते प्रकृतिस्त्वं नियोक्ष्यति स्वभावजेन कौन्तेय निबद्ध स्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्यावशोषितः ईश्वर सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति ब्राह्मयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परं शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानम् आख्यातं गुह्यात् गुह्यतरं मया विमृश्यैतदशेषेण यथेच्छसि तथा कुरु। हरे कृष्णा। सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढमति ततो वक्ष्यामि हे हितम् मन्मना भव मद्भक्तो मद्याजी मां समस्कुरु मामे वैश्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते न तपस्काय न भक्ताय कदाचन न चाशुश्रूषये वाच्यं न च मां योऽभ्यसूयति न च तस्मात् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यः प्रियतरो भुवि अद्येष्यते च य इमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः। हरे कृष्णा। श्रद्धावान् अनसूयश्च शृणुयादपि यो नरः तोऽपि मुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणाम् कच्चित् एतच्छुद्धं पार्थ त्वयैकाग्रेण चेतसा कच्चित् अज्ञानसम्मोहः प्रनष्टस्ते धनञ्जय। अर्जुन उवाच नष्टो मोहः स्मृतिर्लब्धा त्वत्प्रसादात् मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव। संजय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादम् इमम् अश्रौषम् अद्भुतं रोमहर्षणम् व्यासप्रसादात् श्रुतवान् एतद् गुह्यम् अहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयथ स्वयं राजन् संसृत्य
संवादम् इमम् अद्भुतम् केशवार्जुनयो पुण्यम् हृष्यामि च मुहुर्मुहुः तच्च संसृत्य रूपम् अत्यद्भुतं हरे विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिः ध्रुवनीति मति मम ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः। हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण. हरे कृष्णा. सक्कड माताजीनं भारी संतकोन सांगितलं सर. रचना शर्मा, प्रेमा पै, प्रज्ञा भट माताजी, आर्णव पार्थव, हीरा कामत माताजी, अनुपमा माताजी, श्यामला भट माताजी, अक्षता नायक माताजी आणि शैला माताजी सगळ्यांके मस्त मस्त धन्यवाद. आणि भागवत पुराण कोंकणीनं आमके या सगळ्यांके एक अवकाश दिलेल्याक आम्ही तांका आभार जावन आसाची. मस्त मस्त धन्यवाद. ओव्हर टू यू विद्यापे माताजी. हरे कृष्णा. मस्त मस्त धन्यवाद जयंती नाईक माताजी. तुम्ही प्रतिपटी तुमगे टीम घेऊन येतलाची. सो मस्त मस्त धन्यवाद तुमका. अशी प्रति एकादशी येवका म्हणा तुमका निमून घेता. सो तमगेला आज एकादशीचे 8 अध्याय फुल्ला पुराजन भारी चंदकोन वजेले तुमका पुराजनाक धन्यवाद. सो अशी एकादशी या म्हणा तुमगे निमून घेता. हरे कृष्णा. सखीचरण माताजी. हरे कृष्णा. सो सक्कडांके मस्त मस्त धन्यवाद आयच्या भगवद्गीता पारायण केलेल्यांका तशीच टीम मेंबर्स आणि तांगेल टीम लीडर्सांका आणि सक्कड भारी खुशी जाता कसं म्हळ्यार सक्कड फॅमिली ಒಟ್ಟು जावन करता आसाची. बायल चेडू मागीर आता जयंती माताजी टीम ಅಂತ पळयल्यार नत्र पुरा ಒಟ್ಟು जावन चॅन्ट करता आसाची भगवद्गीता. भारी खुशी जाता पळोवच्याक. तशीच तुम्ही तुमगेल फॅमिली मेंबर्सांक एनकरेज करून सगळ्यांक 1 की 2 श्लोका जो 5 श्लोका सांगचे तशें करून तुमगेल एनकरेज करात तांकां. हरे कृष्णा. आणि मोस्ट इम्पॉर्टंटली धन्यवाद विद्यापै माताजीक आणि माया नायक माताजीक इतके 4.5 घंटे कंटिन्युअस बैसून या प्रोग्राम फॅसिलिटेट करच्याक मस्त धन्यवाद तांकां. ते मात्र न्ही विद्यापै माताजी तांगेल बामणाक एनकरेज करता आशिल्ली श्लोका सांगूक केन्नाय येवका म्हणून. व्हेरी नायस. अशीची फॅमिली त्यांनी कृष्ण भक्तीन तू मुखार वच तशी जावो म्हण सांगून सगळ्यां खातीर प्रार्थना करूया. आणि त्यावेळी आता विशेष दिवस आजी पद्मिनी एकादशी पुरुषोत्तम महिन्यांत येत असेल दिवस कोण सकड 1 राउंड चॅन्ट केला की आजी आम्ही म्हणता सच पुरुषोत्तम महिन्यांत आम्ही कसं करता की त्याचे 1000 टाइम्स मोर बेनिफिट मिळता म्हणून. सो 1 राउंड चॅन्ट केलेल्यांका सगळे आता भगवद्गीता पारायण केलेल्यांक 1000 चड टाइम बेनिफिट लाभ मिळता असत. तशीच नेक्स्ट एकादशी एक ऑपॉर्च्युनिटी आसा अधिक मास पुरुषोत्तम म्हणतांतू. सो तांतूय मस्त मस्त जनांनी येवन भाग घेयाची. तशीच भगवद्गीता सुबोधिनी म्हळ्यार सेशन्स आसा मंडे वेडनेसडे फ्रायडे रात्री 8 घंटे म्हणताना. आता 14 अध्याय जाला 15 अध्याय आमगेले योग की पुरुषोत्तम महिन्यांतूची 15 अध्याय स्टार्ट जाता आसा. सो श्लोका वाईस तांतू डिस्कशन असता. सो मिस कोर नाकाची सेशन्स श्लोका वाईस डिस्कशन आमके मेळचे मस्त योग कसं म्हळ्यार घरकडे बशील कडेन आमकां मेळटा आसा. जस्ट लिंक येवन आमी मोबायलार आयला जाल्यार भायर वचूंक म्हणना खंय वचूंक एफर्ट घालूंक म्हणना बशील कडेनच आमकां 15 अध्याय जस्ट एक लिंक ओपन करून तांतूं लॉग इन केला जाल्यार. सो सगळ्यांक विनंती करता आसा मिस कोर नाकाचे पुरुषोत्तम महिन्यांत मेळटा जाल्यार ऑपॉर्च्युनिटी. तशीच विंगड महिन्यात मेळना म्हणना मेळटा जाल्यार देवान स्पेसिफिकली हे मंथाक आणि कार्तिक मंथ पोटेन्सी दिल्लेलो आसा ते यूज करून घेयाची.
हरे कृष्णा. थैंक यू वेरी मच. पद्मिनी एकादशी संपूर्ण भगवत गीता पारायण महोत्सव की जय. श्रीला प्रभुपाद की जय. हरे कृष्णा. ओवर टू यू विद्या माता जी. हरे कृष्णा. हरे कृष्णा. से किचन माताजी मस्त मस्त धन्यवाद तुमका. हरे कृष्णा. सो आज आता मी एंड करूया सेशन माताजी. सो यस माता जी. हरे कृष्णा. हरे कृष्ण. वांछा कल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. अनंत कोटि वैष्णव वृंद की जय. श्रीला प्रभुपाद की जय. हरे कृष्ण. पुराजनक पुनर् धन्यवाद. अशी प्रति एकादशी येऊ का म्हणून तुम्हाला निमून घेता. हरे कृष्ण.